अथो श्रीमद्भागवत महापुराणे परमहंसम संहितायां वैयासिक्यां चतुर्थस्कन्धे द्वादशोऽध्यायः प्रारम्भः श्रीमैत्रोवाच ध्रुवं निवृत्तं प्रतिबुद्धो वैशसाद् अपि तमन्नो भगवान् धनेश्वरः ध्रुवं निवृत्तं प्रतिबुद्ध वैशसाद् अपेतोमन्यं भगवान् धनेश्वरः तत्रागतश्चारणो यक्षकिन्नरैः संस्तूयमानो नवदयत्कृताञ्जलिं श्रीमैत्रुवाच ध्रुवं निवृत्तं प्रतिभूतवैशेषाद् अपेतोमन्यं भगवान् धनेश्वरः तत्रागतश्चारणो यक्षकिन्नरैः स्तूयमानो नवेदयाद् कृताञ्जलिं सीधानुवाच भो क्षत्रियदयाद् परितुष्टोऽस्मीति अनग भो क्षत्रियदयाद् परितुष्टोऽस्मीति अनग यत्त्वं पितामहाददेशाद् वैरं दुस्तयम् अत्ययः न भवान् अवधीत् यक्षान् न यक्षावातरं तव काल एव हि भूतानां प्रभुरप्पयो भावयो न भवान् अवधीत् यक्षान् न यक्षभातरं तव काल एव हि भूतानां प्रभुरप्पयो भावयो अहम् त्वम् इति अपार्था धीरज्ञानात् पुरुषस्य हि स्वप्ने वा भाति अतत् ध्यानाद् यया बद्धो विपर्ययो अहम् त्वम् इति अपार्थ धीरज्ञानात् पुरुषस्य हि स्वप्ने वा भाति अतत् ध्यानाद् यया बद्धो विपर्ययो तद्गच्छ ध्रुवभद्रं ते भगवन्तमधुखजं सर्वभूतात्मभावेन सर्वभूतात्मविग्रहं भजस्व भजनीय अङ्घ्रिमभवाय भवच्छिदं युक्तं विरोहितं शक्त्या गुणमय्यात्ममायया वृणीहि कामं नृपो जन्मनुगतं मत्तस्तम् औत्तानपदे अभिशङ्कितः वृणीहि कामं नृपो जन्मनुगतं मत्त्वहस्तम् औत्तानपदे अभिशङ्कितः वरं वराहोरम्बुजनाभपादयोरनन्तरं त्वं वयमङ्गशुश्रुम वृणीहि कामं नृपो जन्मनुगतम् मत्तोस्तम् औत्तानुपदे अभिशङ्कितः वृणीहि कामं निपूजनमनुगतं मत्तोस्तम् औत्तानुपदे अभिशङ्कितः वरं वराहुरम्बुजनाभोपदयोरनन्तरं त्वां वयमङ्गो शुश्रुम श्रीमैत्रुवाच स राजराजेन वराय चोदित ध्रुवो महाभागवतो महामतिः हरौ स बभ्रे अचलितां श्रुतिं जयातरति अयत्नेन दुरस्तायं तमः तस्यो प्रीतेन मनस्वा त्वं दत्तैलोविलासततः पश्यतो अन्तर्दधेशोऽपि स्वपुरं प्रत्यपद्यत यथा अजयतो यज्ञेशं
क्रतुभिर्भुरीदुक्षिण यथा अजयतो यज्ञेशम क्रतुभिर्भुरीदक्षिण दुब्बक्रिया देवतानं कर्मो कर्मो फलप्रदं यथा यायतो यज्ञेशम क्रतुभिर्भुरीदक्षिण दुब्बक्रिया देवतानं कर्मो कर्म फलप्रदं सर्वात्मनि उच्यते असर्वे तीव्रौघं भक्तिमुद्वहन ददर्शात्मनि भूतेषु तमेवावस्थितं विभुं सर्वात्मनि अच्युते असर्वे तीव्रौघं भक्तिमुद्वहन ददर्शात्मनि भूतेषु तमेवावस्थितं विभुं तमेव शीलसंपन्नं ब्रह्मण्यं दीनवत्सलं गोप्तारं धर्मसेतूनां मे निरे पितरं प्रजा षठोत्रिंशद वर्ष सहस्रम ससासु खितिमंडलम भोगैः पुण्यक्षयम् कुर्वन् अभोगैः रसभोक्षयम् अशुभोक्षयम् एवं बहुसवं कालम् महात्मा अविचलेन्द्रिय एवं बहुसवं कालम् महात्मा अविचलेन्द्रिय त्रिवर्गौ पोयिकम् त्रिवर्गौ कैपं हित्वा पुत्रायाद् अदाद् निपुनासनम् एवं बहुसवं कालं महात्मा अविचलेन्द्रिय त्रिवर्गौपोकं नीत्वा पुत्रायदत् निपुनासनम् मन्नमानो इदं विश्वं मायारोचितमात्मनि अविद्यारोचितो सपनो गंधर्व नगरोपमं आत्मो आत्मो स्त्री अपत्तो सुहिदो आत्मो स्त्री अपत्तो सुहिदो बलो वृद्धकोशः आत्मो स्त्री अपत्तो सुहिदो बलो वृद्धकोश अंतः पुरम आत्मो स्त्री अपत्त सुहृदो बलमृद्धकोश कौकोशम अंतःपुरम परिविहारो भुवश्चरम्य आत्मो स्त्री अपत्त सुहृदो बलमृद्धकोश अंतःपुरम परिविहारो भुवश्चरम्य भूमंडलम जलधिमेखलामकलय भूमंडलम जलन भूमंडलम जलधिमेखलम आकलय्य कालोपसृष्टमिति सप्रजजो विशालयम् तस्यां विशुद्धकरणः शिवो बार्बिगायो तस्यां विशुद्धकरणः शिवो बार्हिगायो तस्यां विशुद्धकरणः शिवो बार्हिगायो बध्यासनं जितो मरुत् मनसाहृताक्षः तस्यां विशुद्धकरणः शिवो बार्हिगायो बध्यासनं जितो मरुन् मनसाहृताक्षः स्थूले दधारो भगवदपतिरूपो एतत् ध्यायंस्तदव्यवहृतौ वैश्रीयत्समाधौ भक्तिं हरो भगवती प्रहवन् अजस्रोमानन्दबाष्पकलया मुहुरार्द्वमानः विक्लिद्यमानहृदयोः पुलकाचिताङ्गो नात्मानम् अस्मरत् असौ इति मुक्तलिङ्गः सददर्शो विमानाग्रं नवसो अवतरत् ध्रुवः सददर्शो विमानाग्रं नवसो अवतरध्रुवः बिभ्राजयत् दशो दिशो राकपौतिमिबोदितं तत्रानुदेवपवरौ चतुर्भुजौ श्यामौ किशोरौ अरुणौ अम्बुजेक्षणौ तत्रानुदेवपवरौ चतुर्भुजौ श्यामौ किशोरौ अरुणो अम्बुयेक्षणो स्थित्यो अवस्थोऽव्यगदां सुवाससौ
किरीटो हारंगदो चारु कुंडलो विज्ञायो तो उत्तम गायको किंकरो अभुत्थितः साद्दसो विस्मृत क्रमः विज्ञायो तो उत्तम गाय विज्ञायो तो उत्तम गायो किंकरो अभुत्थितः साद्दसो विस्मृत क्रमः ननामो नमानि गृणन् ननामो नामानि गृणन् मदुद्दिशः पार्षद प्रधानो इति संहृतांजलिः त्वं कृष्णोपादाभिनिविष्ट चेतसं बध्याञ्जलिन् प्रश्रयन् नम्रकन्दरं सुनन्दनन्दौ उपसृत्तो स्वस्मितं प्रीत्योचतु पुष्करनाभो सन्मतौ श्री सुनन्दौ उवा श्रीसुनन्दनन्दौ उचतु भो भो राजन् सुभद्रं ते वाचो नो अवहितः शृणु भो राजन् सुभद्रं ते वाचो नो अवहितः शृणु यं पञ्चो वर्षस्तपसा भवान् देवम् अतितृपत् तस्याखिल जगत् धातुरावं देवस्य सारंगिनः तस्याखिल जगत् धातुः रावं देवस्य संगिनः पर्षदो इहो संप्राप्तो नेतुं त्वां भगवत्पदं सुदुर्जयं विष्णुपदं जीतं तया यत् सुरयो अप्राप्तो विचक्षति परम् सुदुर्जयं विष्णुपदं जीतं तया यत्सूरयो अप्राप्तो विचक्षति परम् आतिष्ठो तच्चन्द्रो दिवाकरादयो गृहार्को तारः परिशन्ति दक्षिणम् अनास्थितं ते पितृभिरन्नैरोऽपि अङ्गो कर्हिचित् आतिष्ठो जगतां बन्धम् तद्विष्णुः परमं पदम् अनास्थितं ते पितृभिरन्नैरोऽपि अङ्गो कर्हिचित् आतिष्ठो जगतां बन्धं तद्विष्णुः परमं पदम् एतद्विमानो प्रवरम् उत्तमश्लोकमौलिना एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितो एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितो मायुषः आयुष्मन् अधिरूढं तमर्हसि एतद्विमानप्रवरो उत्तमश्लोकमौलिना उपस्थापितम् आयुष्मन् अधिरूढं तमर्हसि श्रीमत्युवाच एवं वैकुण्ठो निजज्यो मुख्ययोर्मदुच्युतं वाचं मुरुक्रमप्रियः श्रीमद्रुवाच निशम्मो वैकुण्ठो निजज्यो मुख्ययोर्मदुच्युतं वाचं मुरुक्रमप्रियः कृताभिषेकः कृतो नित्यमङ्गलौ मुनीन प्रणम्याशीषो बब्बो बादयत् श्रीमद्वाजो निशम्म वैकुण्ठो निजज्जो मोक्षयोर्मदुच्युतं वाचं उरुक्रमप्रियः कृताभिषेकः कृतो नित्यमङ्गलो मुनीन प्रणम्याशीषम् अब्भो बादयत् परित्वाभ्यर्चो धिष्णाग्रं पार्षदौ अभिबन्ध च येषो तदधिष्ठातुं बिभ्रद्रूपं हिरण्मयं
तदुत्तान पदह तदुत्तानो पदह पुत्रो ददर्शान्ति कम्मागतम् मृत्योर्मूर्धि पदं दत्वा आरोहाद्भुतं गृहं तदा दुन्दुभयो ने दुर्मृदङ्गोपनवादयोः गन्धर्वमोक्षः प्रजज्ञुः पेतुः कुसुमो दृष्ट्वयो स च सरलोकं मारुक्षानु सुनितिं जननीं ध्रुवं ध्रुव तदा नेदुरु तदा दुन्दुभयो नेदुर्मृदङ्गोपनवादयोः गन्धर्वमोक्षः प्रजज्ञु पेतुः कुसुमभीष्टयोः स च सर्लोकं मारुक्षणो सुनितिं जननीं ध्रुवः अन्वस्मरद् अगम हित्वा दीनां जस्य स्त्रीविष्टपम् यदि व्यवस्थितं तस्सो व्यवसायु सुरत्तमो इति व्यवसितं तस्सो व्यवसायु सुरत्तमो दर्शयामासतुर्देवीं पूरोजानेनो गच्छन्तिम तत्र तत्र प्रशंसद्भिः पथि वैमानिकै सुरै अवकीर्यमानो ददृशे कुसुमै क्रमशो गृहान् त्रिलोकीं देवजानेन स अतिव्रजमुनीनमपि परस्ताद् यद् ध्रुवो गतिर्विष्णोः पदम् अथाभुगात् यद्भ्राजमानं स्वारुचिरैव सर्वतो यद्भ्राजमानं स्वरुचैव सर्वतो लोकास्त्रयो हि अनु बिभ्राजन्त एते जन्नाब्रजन् जन्तुषु जे अनुगृहा व्रजन्ति भद्राणि चरन्ति जे अनीशं शान्तः समदृशः शुद्धः सर्वभूतानुरञ्जन यान्ति अञ्जसाच्युतपदम् अच्युतप्रियबान्धवः इति उत्वानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्त्रयानां लोकानां चूडामणि रीवामलः इति उत्वानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्त्रयानां लोकानां चूडामणि रीवामलः गंभीरवेगोऽनिमिषं ज्योतिषां चक्रमाहितं जस्मिन् भ्रमति कौरवो मेध्यामिव गवां गणः महिमानं विलक्ष्यासो नारदो भगवान् ऋषिः आतोद्यं विनुदन् श्लोकानो शत्रे अगायत् प्रचेतसम् नूनं सुनीतेः पतिदेवतायाः तपः प्रभावस्य सुतस्वतां गतिं दृष्ट्वा भूपयानपि वेदोवादिनो नैवाधिगन्तुं प्रभवन्ति किं निपः यः पञ्चवर्षो गुरुदारुवाक्षरैर्भिन्नेन यातो हृदयेन दूयता वनं मदादेशकरो अजितं प्रभुं जिगायो तद्भक्तगुणैः पराजितं यः खत्रबन्धुर्भुवि तस्याधिरूढो मन्यारुरुख्येदपि वर्षपूहै जः खत्रबन्धुर्भुवि तस्याधिरूढो मन्यारुरुख्येदपि वर्षपूहै यः खत्रबन्धुर्भुवि तस्याधिरूढो मन्यारुरुख्येदपि वर्षपूहै
षठो पंचवर्षो जदहो षठो पंचवर्षो जदहो भीरल्पई षठो पंचवर्षो जदहो भीरल्पई प्रसादो वैकुंठम अभाव तत्प्रदम से मैत्रवाच एतत्ते अभिहितं सर्वं यत् पृष्ठो अहमिहो तया ध्रुवशोद्दाम यशसश्चरितं सन्मतं सतां धन्यं यशस्यं आयुष्यं पुण्यं सस्तयनं महत् शार्ग्यं ध्रौपं मौनम् अस्यां प्रशस्यं अघोमर्षणं श्रुत्वैतत् श्रद्धया अभिघ्नम् अच्युतो प्रियचेष्टितं भक्तिर्भवेद भगवती यया क्लेशसंशयः महत्तम इच्छन्तः स्थिरतां महत्तम इच्छन्तः स्थिरतां श्रोतु शिलादयो गुणः यत्रो ते यः तदिच्छुनां मनो यत्रो मनुष्यनां प्रयतः कीर्तयत् प्रातः समो वायेति जनवनं स्वयं पुण्यश्लोकस्य ध्रुवस्य चरितं महत् पौर्णमास्यां सिनीबाल्यां पौर्णमास्यां सिनीबाल्यां द्वादश्यां श्रवणे अथो वा दिनक्षये व्यातिपाते संक्रमे अर्कदीने अपि वा श्रावयेत् श्रद्धधानानां तीर्थोपादो प्रियाश्रयः नेच्छंस्तत्रात्मनात्मनं श्रावयेत् श्रद्धधानानां तीर्थोपादो प्रियाश्रयः नेच्छंस्तत्रात्मनात्मनं संतुष्टो इति सिद्धति ज्ञानम् अज्ञाततत्त्वायो ज्ञानम् अज्ञाततत्त्वायो ज्ञानम् अज्ञाततत्त्वायो जो दध्यात् सत्पथि अमृतं कृपालोर्दीननाथस्य देवहस्तस्यानुगृह्णति इदं मया ते अभिहितं कुरुद्बहो ध्रुवस्य विख्यात विशुद्धकर्मणः हित्वार्भोको किरणकानि मातुर्गृहञ्च विष्णुं शरणं जगाम इति श्रीमद्भागवते महाप्रभवहंससंहितायां वैयासिक्यां चतुर्थस्कन्धे ध्रुवचरित्रं नाम द्वादशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराण परमहंसान संहितायां वैयासिक्यां चतुर्थस्कन्धे त्रयोदशोऽध्यायः प्रारम्भः श्रीसुतोवाच निशम्मो कौसारवेण उपवर्णितं ध्रुवस्य वैकुण्ठो पदाधिरोहणं प्रौढभावो भगवती अदक्षये प्रष्टुं पुनस्तं विदुरो प्रचक्रमे श्रीसुतोवाच निशम्यो कौसारवीन उपवर्णितं निशम्म कौसारवीन उपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभाव भगवति अध्यक्षजे प्रष्टुं पुनःस्त्वं विदुरो प्रचक्रमे श्रीविदुरुवाच के ते प्रचेतसो नाम कस्यापत्यानि सुब्रतो कस्यान्वयि प्रख्यातः कूतो वा शत्रुमासत मन्ये महाभगवतं नारदं देवो दर्शनं मन्ये महाभागवतं नारायणं देवदर्शनं येन प्रोक्तः क्रियायोगः परिचर्या विधिर्हरे सधर्मशीलै पुरुषैर्भगवान् यज्ञपुरुषः इज्यमानो भगवता नारदे नेडीतः किल सधर्मशीलै पुरुषैर्भगवान् यज्ञपुरुषः इज्यमानो भगवता नारदेने इडितः किल यास्ता देवर्षीणा तत्रो वर्णिता भगवद्कथा मह्यं शुश्रूषवे ब्रह्मण् कृत्स्नेना चष्टुमर्हसि
श्री मैत्रोवाच ध्रुवस्व चोत्कलः पुत्रः पितरी प्रस्थिते वनम सार्वभौमो श्रियं नैच्छद् अधिराजासनं पितुः सजनमनो उपोषान्त्वात्मा निस्संगो समदर्शनः ददर्श लोके विततमात्मनं लोकमात्मनि आत्मनं ब्रह्म निर्वाणं प्रत्यहो स्तमिता विग्रह आत्मानं ब्रह्म निर्वाणं प्रत्योस्तमितो विग्रह विग्रहं आत्मानं ब्रह्म निर्वाणं प्रत्योस्तमित विग्रहं अबोरोधो रसैकात्मानं आनंदमनुसंततम् अव्यावच्छिन्न योगाग्नि दग्धो कर्म मलाशयोः स्वरूपम् अबोरुन्धानो नात्मनो अन्यत्तदैक्षतो जडांधो वधीरो उन्मत्तमुकुर मुकाकृति रतत्मतिः जडांधो वधीरो उन्मत्तो मुकाकृति रतत्मतिः लक्षितः पथि बालानां प्रशान्तार्चिरिव अनलः मत्वा त्वं जडो उन्मत्तं मत्वा त्वं जड उन्मत्तं कुलो वृद्धः समन्त्रिणः वत्सरं भूपतिं चक्रूर जव्यसां भ्रमे सुतं सुवीथि वत्सरस्ते वत्सरेष्टा सुवीथि वत्सरेष्टा भार्या सूतो षडात्मजान पुष्पार्णं तिग्मोकेतुञ्च ईशम ऊर्यं वसुं जयं पुष्पार्णशो प्रभाभार्या पुष्पार्णशो प्रभाभार्या दोषा च देव बभूवतुः प्रातोर्मध्यदिनं सायं इति हि आसनो प्रभासुतः प्रदोषो प्रदोषो निशीथो प्रदोषो निशीथो बुष्टो इति दोषासुतास्त्रयो प्रदोषो प्रदोषो निशीथो बुष्टो इति दोषासुतास्त्रयो बुष्टः सूतं पुष्करिण्यां सर्वतेजो समादधि सचक्षुः सूतं माकुत्यां पत्न्यां मनुम् अवापः मनोरसूत महेशी विरोजानो नड्बलासुतान् पूर्वं पूर्वं कृष्णं पूर्वं कृष्णमृतं पूर्वं कृष्णमृतं दुम्नं सत्योवन्तं धृतं व्रतम् अग्निष्टोमो मत अग्निष्टोमं मत तीरात्रं प्रद्युन्मं शिवीं उल्लुकम् उल्लुको अजनयत् उल्लुको अजनयत् पुत्रान् पुष्करिण्यां षडोऋतु सरुत्तमान् उल्लुको अजनयत् पुत्रान् पुष्करिण्यां षडुत्तमान् अङ्गं सुमनसं स्वातिं क्रोतुम् अङ्गीरसं गयं सुनीथाङ्गस्य सुनीत अंगस्य या पत्नी शुशुवे वेणुमूलवनम जद्दौशिल्लात् सराजसीर निर्विन्नो निरगात्पुरम सुनीतांगस्यो वा सुनीत अंगस्य या पत्नी शुशुवे वेणुमूलवनम जद्दौशिल्लात् सराजसीर निर्विन्नो निरगात्पुरात् जमांगो जम अंगो शेपुः कुपिता बग्बज्रा मुनयो किल गताशो गताशोस्तस्यो भुयस्ते ममंथुर दक्षिणं करम अराजके अराजके तदा लोके दस्युभिः पीडिता प्रजाः अराजके तदा लोके दस्युभिः पीडिता प्रजाः जातो नारायणांशेन पितुराद्यः क्षितीश्वरः श्री विदुर्वाच तस्यो त
तस्यो शीलो निदेहे साधर ब्रह्मणस्यो महात्मनः श्रीविदुर्वाच तस्यो शीलो निदेहे साधर ब्रह्मणस्यो महात्मनः राज्ञः कथम अभुद्दुष्टा प्रजा यद विमना जजु किं किं वा अंहो बेन किं किं वा अंहो बेन उद्दिश्यो ब्रह्मदंडम अयुंजुन किंबा अंहो बेनो उद्देश्य ब्रह्मदंडम अयुंजुन दंड व्रतो धरे राज्ञी मुनयो धर्म कोविदः नाधेयो नाबद्धयो नाबद्धयो प्रजापालो नाबद्धेय प्रजापालो प्रजाभिरघो बानपि जदसौ लोकपालानं बिभर्ति ओयो सतेयसा नाबद्धेय प्रजापालः प्रजाभिरघो बानपि जदसौ लोकपालानं बिभर्तो ओयो सतेयसा एतदाख्याये मे ब्रह्मन् सुन सुनिथात्मजोचेष्टितं सद्दधानाय भक्त्वाय त्वं परावरो वित्तमः श्री मैत्रुवाचो अंगो अश्वमेधं राजर्षि राजहारो महाक्रतुं नाजुगमुर्देवतास्तस्मिन्नाहु ना आहुता ब्रह्मवादिवि श्री मैत्रुवाचो अंगो अश्वमेधं राजर्षिर्राजहारो महाक्रतुं नाजुगमुर्देवतास्तं तस्मिन्नाहुता ब्रह्मवादिवि श्रीमैत्रुवाचो अंगो अश्वमेधं राजर्षिर्राजहारो महाक्रतुं नाजुगमुर्देवतास्तस्मिन्नाहुता ब्रह्मवादिवि त ऊचुर्विस्मितास्तातु जजोमानं अथोरित्यः हविषी हुयमानानि नाते गृह्णन्ति देवतः राजन् हविंषी दुष्टानि राजन् हविंषद्दुष्टानि राजन् हविंषि अदुष्टानि श्रद्धया साधितानि ते राजन् हविंषि अदुष्टानि श्रद्धया साधितानि ते राजन् हविष्वादुष्टानि श्रद्धया साधितानि ते छन्द्यांसि अयातुयामानि जोजितानि धृतव्रतै न विदामहे देवानां हेलनं वयम् अनुमपि न विदामेहो देवानां हेलनं वयम् अनुमपि जन्न गृह्णन्ति भागान् सानुजे देवः कर्म साक्षिणः श्रीमैत्रुवाचो अंगो द्विजवचः श्रुत्वा जयमानः सुदुर्मनः तत्प्रष्टुं व्यश्रीयद्वाचं सदस्यांस्तदनुगया नागच्छन्ति आहुता देवा न गृह्णन्ति गृहाणिः नागच्छन्ति आहुता देवा न गृह्णन्ति गृहाणिः सदसम्पत्तयो ब्रूतो किम् अवद्यं मया कृतं सदसम्पत्तयो उचु नरो देवेहो भवतो नागं तावदमनाक्षितं सदसम्पत्तयो उचुः नरो देवेहो भवतो नागं तावदमनाक्षितम् अस्ति एकं प्राप्तनमघं जर्हि यदिहेद्रिक् तमप्रजः सि नरो देवेहो
नरदेवेहो नरोदेव एहो भवतो नागम तावत् मनाक् स्थितम् नरो देव इहो भवतो नागम तावत् मनाक् स्थितम् अस्ति एकं प्राप्तनमघम् यदि हेद्रिक् तम अप्रजः तथा साधयो भद्रं ते आत्मनं सुप्रजं निपो इष्टस्ते पुत्रकामस्सो पुत्रं दास्यति हि यज्ञभुक् तथा सभागो धेयानि तथा सभागो धेयानि गृहीष्वन्ति दिवौकशः यद्यज्ञपुरुषो साक्षाद् अपत्वायो हरिर्भृतः तां स्थानो कामानो हरिर् दद्यात् जानयानो कामयति जनः आराधितो यथैवैष तथा पुंसां फलोदयः इति व्यवस्थिता विप्रहस्तस्यो राज्ञः प्रजातये इति व्यवस्थिता विप्रहस्तस्यो राज्ञः प्रजातये पुरोड्डासं निरवोपनं निरवोपनो शिपिबिष्ठाय विष्णवे तस्माद् पुरुषोत्तस्थौ तस्माद् पुरुषोत्तस्थौ हेमो माल्यं मलाम्बर तस्माद् पुरुषोत्तस्थौ हेमो माल्यं हेम माल्यं मलाम्बर तस्माद् पुरुषोत्तस्थौ हेमो माल्य अमलाम्बरः हिरण्मयेन पात्रेण सिद्धो मादाय पायसं सविप्रानुमतो राजा गृहीत्वाञ्जलिर्नौदनम् अवग्रायो मुदा युक्तः प्रदात् पत्न्या उदारथि सा तत्पुंसोवनं राज्ञी प्राश्यो वै पत्तुराधदे सा तत्पुंसोवनं राज्ञी प्राश्यो वै पत्तुराधदे गर्भं कालोपावृत्ते कुमारं शुशुभे अप्रजः सबालो एव पुरुषो मातामहमनुव्रतः अधर्मांशोद्भवं पुत्रं सबालो एव पुरुषो मातामहमनुव्रतः अधर्मांशोद्भवं मृत्युं तेनाभवद् अधार्मिकः स सरासनम् उद्दम्य मृगयोर्वनुगोचरः हन्ति असाधुर्मृगानो दिनानो वेनो असौ अति अरोदज्जनः स सरासनम् उद्दम्य मृगयोर्वनुगोचरः हन्ति असाधुर्मृगानो दिनानो वेनो असौ बेनो असौ इति अरुदज्जनः आक्रीडे क्रीडतो बालानो वयस्वान् अतिदारुणः प्रहस्योन् निरणो क्रोशः पशुमारम् अमारयत् त्वं विचक्षो खलं पुत्रं शासनैर्विविधैर्निपो जदा न शासितुं कल्पो भृशमाशिसुदुर्मनः प्रायेण अभर्जितो देवो जे अप्रजागृहमेदिनः कदापत्याभृतं दुःखं जेन विन्दन्ति दुर्भरं यतः पापीयसि कीर्तिरधर्मश्च महानुनीनाम् यतो विरोधः सर्वेषां यतो आधीरणन्तक यतः पापीयसि कीर्तिरधर्मश्च महानुनीनाम् यतः पापीयसि कीर्तिरधर्मश्च महानुनीनाम् यतो विरोधः सर्वेषां यतो आधीरणन्तकः कस्थं प्रजापदेशं वै मोहबन्धनमात्मनः
पंडित बहु मन्ने तो जदर्थः क्लेशोदा गृहा कदापत्यं वरं मन्ये कदापत्यं वरं मन्ये सदापत्यात् सुचां पदात् कदापत्यं वरं मन्ये सदापत्यात् सुचां पदात् निर्विदेतो गृहात् मत्तु यत् क्लेशो निवहा गृहा कदापत्यं वरं मन्ये सदापत्यात् सुचां पदात् निर्विदेतो गृहात् मत्तु यत् क्लेशो निवहा गृहा एवं स निर्विन्न मना निपो गृहान् निशीथो उत्थायो महोदयोदयात् एवं स निर्विन्न मना निपो गृहात् निशीथो उत्थायो महोदयोदयात् अलब्धो निद्रो अनुपोलक्षितो निभिर्हित्वा गतो बेनो शुभं प्रसुप्तां विज्ञायो निर्विद्धगतं पतिं प्रजाः पुरोहिताम् अपत्तो सुहृदगणादयोः विज्ञायो निर्विद्धो गतं पतिं प्रजाः पुरोहितम् आमात्तो सुहृदगणादयोः विचिक्युर्वाम् अतिशोककातुरा यथा निगूढं पुरुषं कुयोगिनः विचिक्युर्वाम् अतिशोककातुरा यथा निगूढं पुरुषं कुयोगिनः अलक्षयन्तः पदवीं प्रजापतिर्हतोद्दमः प्रत्युपस्थितो ते पुरीं ऋषिणो समेतानो अभिबन्धो शास्रवो ऋषिणो समेतानो अभिबन्धो शास्रवो न वेदयं कौरवो भर्तिर्विप्लवम् इति श्रीमद्भागवतजी महापुराणे परमहंससंहितायां वैयासिक्यां चतुर्थस्कन्धे अंगो प्रवज्यानाम त्रयोदशोऽध्यायः समाप्तः अथो श्रीमद्भागवतजी महापुराणे परमहंससंहितायां वैयासिक्यां चतुर्थस्कन्धे चतुर्दशोऽध्यायो प्रारम्भः श्रीमद्रुवाच भगवादयस्ते मुनयो लोकानां क्षेमदर्शिनः गुप्तेर्यस्वति वहिनीणां पश्यन्तः पशुशाम्मतां श्रीमद्रुवाच भगवादयस्ते मुनयो लोकानां क्षेमदर्शिनः प्राप्तोर्यस्वति वहिनीणां पश्यन्तः पशुशाम्मतां वीरो मातरो माहुयो वीरमातरमाहूयो सुनीतां ब्रह्मवादिनः प्रकृत्वा सन्मतं वेनम् अभो सिञ्चन् प्रतिं भुवः श्रुत्या निपासनगतं वेणुमितु गुरुशासनं निलुल्योर्दशभः सद्यो सर्पस्तत्र इवाखवः श्रुत्या निपासनगतं वेनं मृत्युग्रोशासनं निलुल्योर्दशभः सद्यः सर्पस्तस्ता इवाक्षवः स आरुरो निपस्थानम् उन्नद्धो अष्टो विभूतिवि स आरुरो निपस्थानो उन्नद्धो अष्टो विभूतिभिः अवो मेने महाभागानो स्तब्धः संभासितः शतः एवं मदान्धोत्सिक्तो निरङ्कुश इव दीपः एवं मदान्धोत्सिक्तो निरङ्कुश इव दीपः पर्यटनरतमास्तायो कम्पयन्निवो रोदसी न जोष्टव्यं न दातव्यं न होतव्यं द्विजः कचित् इति न्यवारयद्धर्मं भेदि घोषेण सर्वतो विनस्यावेक्षो मुनयो दुर्वित्वस्य विचष्टितं विमिशो लोको व्यासनं
कृपयो ऊचु स शत्रुण अहो उभयतः प्राप्तं लोकस्सो व्यासनं महत् दारुणी उभयतो दारुण्यो उभयतो दीप्तो इव तस्करो पालयो अराजको भयादेशो अराजको भयादेशो कृतो राजो अतद अर्हण ततोऽपि आसीद् भयोः भयस्तु अद्य कथं साधुषस्ति देहिनम् अराजको भयादेशो कृतो राजा तद अर्हण ततोऽपि आसीद् भयोः भयो भयस्त्वन्तु अद्य कथं साधुषस्ति देहिनम् अहेरिवो पयोः पोषः अहेरिवो पयोः पोषः पोषकस्वापि अनर्थविद्वेणः प्रकृत्वैव खलः सुनीत्वा गर्वसम्भवः अहेरिवो अहेरिवो पयोः पोषः पोषकस्वापि अनर्थविद्वेणः प्रकृत्वैव खलः सुनीत्वा गर्वसम्भवः निरूपितः प्रजापालः स जिघांसवि वै प्रजहा तथापि शान्तयेमाम् अमुम् तथापि शान्तयेमाम् अमुन् नास्मास्तत्पातकं स्पृशेद् तद्वद्भिरसदवृत्तो तद्वद्भिरसदवृत्तो वेणो अस्माभिः कृतो निपः तथापि सन्तये माम् अमुं नास्मात्तत्पातकं स्पृशेत् तथापि सन्तये माम् अमुं नास्मांस्तत्पातकं स्पृशेत् त्वाद् विद्वद्भिरसद्वृत्तो त्वाद्विद्वद्भिरसद्वृत्तो वेणो अस्माभिः कृतो निप स्वान्तितो यदि न स्वान्तितो यदि न वाचं न गृहीष्वति अधर्मकृत् लोको धिक्कारो सन्दग्धं दहिष्वामो सतेयसा एवम् अद्धो वसायैनम् एवं मद्दो वसायैनं मुनयो गुडमन्नवः उपव्रजाब्रुवणोऽपीनं सान्त्वयित्वाथोसामभि सिमुनपचे मुनयोचु निपवर्जो निबोधयितत् निपवर्जो निबोधयितद् निपोवर्जो निबोधयितत् यत्ते विज्ञप विज्ञापयाम भो आयुः श्रीबलो कीर्तीनां तवोतातो विवर्धनं सिमुनौच निपवर्जो निबोधयितात् निपवर्जो निबोधयितात् यत्ते विज्ञापयाम भो आयुः श्री बलो कीर्तीनां तवोतातो विवर्धनं धर्मो आचरितः पुंसां वाङ्मनः कायो शुद्धिभिः लोकान् विशोकान् वितरति अप्यायनन्तीम् असङ्गीनां धर्मो आचरितः पुंसां वाङ्मनः कायो शुद्धिभिः लोकान् विशोकान् वितरति ओपि आनन्तम् असङ्गीनां स ते मा विनश्येत् वीर प्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिरैश्वर्याद् अवोरोहति राजन् असाधु अमत्वैभ्योश्चौरादिभ्यो प्रजानिप राजन् असाधु अमत्वैभ्योश्चौरादिभ्यो प्रजानिपः रक्षन् यथा बलिं गृह्णन् इह प्रेत्तो च मोदति यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपुरुषः इज्जते सेन धर्मेण जनैर्वर्णाश्रमात्मकै तस्योराज्ञो महाराजो भगवान् भूतभावन परितुष्वति विश्वात्मा तिष्ठतो निजशासने
तस्मिन् तुष्टे तस्मिन् तुष्टे किमप्राप्यम् तस्मिन् तुष्टे किमप्राप्यम् जगताम ईश्वरेश्वरे लोकः सपाला हि एतस्मै हरन्ति बलिमादृतः एवं सर्वो लोकामरयज्ञो संग्रहम् तस्मिन् तुष्टे किम् अप्राप्यम् जगताम ईश्वरेश्वरे लोकः सपाला हि एतस्मै हरन्ति बलिमादृतः त्वं सर्वलोकामर त्वं सर्वलोकामरो यज्ञसंग्रहम् त्वं सर्वलोकामरो यज्ञसंग्रहम् त्रयीमयं द्रव्यमयं तपोमयं त्वं सर्वलोकामरो यज्ञसंग्रहम् त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचित्रैरजजतो भवान् ते राजन् स देशानुरुद्धमर्हसि त्वं सर्वलोकामरो यज्ञसंग्रहम् त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचित्रैर्जजतो भवान् ते राजन् स देशाननुरुद्धमर्हसि यज्ञेन जुष्माद्विश्वै दीयातिभिर्वितायमानेन सुरः कलाहरिः यज्ञेन युष्मद्विषये दीयातिभिर्वितायमानेन सुरः कलाहरिः शिष्टाशु तुष्टा प्रदिशन्ति शिष्टाशु तुष्टः प्रदिशन्ति वाञ्छन्ति तद् हेलनं नार्हसि वीरचेष्टितुं शिवेन वाचो बालिशाबतो यूयं वा अधर्मी धर्ममानिनः जे वृत्तिदं पतिं हित्वा जारं पतिम् उपासते अवजानन्ति ममी मूढा नृपोरूपीणमेश्वरं नानु विन्दन्ति ते भद्रमिहो लोके परत्र च को योग्यपुरुषो नाम यत्रोभो भक्तिरीदृशी भर्तिर्स्नेहो भर्तिर्स्नेहो विदूराणां यथा जारे कुयोषितां को योग्यपुरुषो नाम यत्रोभो भक्तिरीदृशी भर्तिर्स्नेहो विदूराणां यथा यारे कुयोषितां विष्णुर्विरिञ्चो गिरिशो इन्द्रो वायुर्यमो रविः पर्जन्यो धनदहो सोमः कृतिरग्निरपांस्पतिः एते च अन्ये च विबुधाः प्रभवो वरुषापयोः देहे भवन्ति निपतिः सर्वदेवो मयो नृपः तस्माद् मां कर्मभिर्विप्रा जजध्वं गतमत्सरा बलिञ्च मह्यं हरत मत्तो अन्नः को अग्रभुक्पुमान् श्रीमैत्रवाचो इत्यं विपर्ययमतिः पापीयानुत्पथं गतो अनुनियमानस्तद्याज्ञां न चक्रे भ्रष्टो मङ्गलः श्रीमैत्रवाच इत्थं विपर्ययमतिः पापीयानुत्पथं गतो अनुनियमानस्तद्याज्ञां न चक्रे भ्रष्टमङ्गलः इति ते असत्कृतास्तेन दीयः पण्डितमानिना भग्नायां भव्यो याज्ञायां तस्मै विदुरोच्चुक्रधु हन्यताम् एषो पापः प्रकृतिदारुणः हन्यताम् एषो पापः प्रकृतिदारुणः जीवन् जगदशौ आशु कुरुते भस्मस्वाध्रुवम् नायम् अर्हति असद्वृत्तो नरदेवो वरासनं जो अधियज्ञो पतिं विष्णुं विनिन्दति अनपत्रपः को वैनं परिचक्षितो को वैनं
को वैनम परिचक्षितो बेनमे बेनमे एको मृते अशुभम को वैनम परिचक्षितो बेनम एको मृते अशुभम प्राप्तो ईदृशम ऐश्वर्यम जदनु गृहवा जन इत्वं व्यवोषिता हन्तुं ऋषयो इत्थं व्यवोषिता हन्तुं ऋषयो रुरमण्डवः निघ्नन्तुर्हुङ्कृतैर्बेणं निघ्नन्तुर्हुङ्कृतैर्बेणं हतम् अच्युतनिन्दया ऋषिभिः स्वाश्रमपदं गति ऋषिभिः स्वाश्रमं पदं गति पुत्रो कलेवरं सुनीता पालयामासो विद्यायोगेन शोचति एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुतः एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुतः हुत्राग्निनो षत्पथाश्चक्रुर् उपविष्टा सरित्तटे एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुतः हुताग्निनो षत्कथाश्चक्रुर् उपविष्टा सरित्तटे विक्षोत्थितानो तदुत्पातानो अहुर्लोको भयंकरानो विक्षोत्थितानो तदुत्पातानो आहुर्लोको भयंकरानो ओपि अभद्रम अनाथया ओपि अभद्रम अनाथया दस्युभ्यो न भवेद् भुवः एवं ऋषन्त ऋषयो धावतां सर्वतो दिशं एवं ऋषन्तो ऋषयो एवं ऋषन्तो ऋषयो धावतां सर्वतो दिशं पांशुः समुत्थितो भूरिश्चौरानां अविलुम्पतां तदुपद्रवमाज्ञायो लोकस्य वसुलुम्पतां भर्तरी उपरते तस्मिन् नान्न भर्तरी उपरते तस्मिन् नान्नञ्च जिघांसतां तदुपद्रवमाज्ञाय लोकस्य वसुलुम्पतां भर्तरी उपरते तस्मिन् नान्नञ्च जिघांसतां चौरप्रायं जनोपदं हीनसत्यम् अराजकम् लोकानो नारायणन शक्त्या लोकानो नारायण शक्त्या लोकानो नारायण शक्त्या योऽपि तद्दोषो दर्शिनः चौरप्रायं जनपदं हीन सत्यम् अराजकं लोकानो नारायण शक्त्या योऽपि तद्दोषो दर्शिनः ब्रह्मन् समदृक्षान्तो दिनानां समपेक्षकः श्रुवति ब्रह्म तस्यापि भिन्नभण्डादपयो यथा नाङ्गस्सो वंशो राजर्षेर्येषो संस्थातुम् इहार्हति अमोघो विर्याहि नृपा वंशे अस्मिन् केशवाश्रयः नाङ्गस्यो वंशो राजर्षेर्येषो संस्थातुम् अर्हति अमोघवीर्याहिनी पावंसे अस्मिन् केशवाश्रयः विनिश्चित्वैवं ऋषयो विपन्यस्यो महीपतेः विनिश्चित्वैवं ऋषयो विपन्यस्यो महीपतेः ममन्थुर् उरुं तरसा तत्रासीद् बाहुको नरः काककृष्णो अति हर्षो साङ्गो हर्षो बाहुर्महाहनु हर्षोपान निम्नुनासाग्रो रक्ताक्षस्ताम्रमूर्धज काककृष्णो अति हर्षाङ्गो हर्षो बाहुर्महाहनुः
हर्षोपन हर्षोपानो निम्नोनासाग्रो रक्ताक्षोस्ताम्रमूर्धय तन्तुते अवनतः दीनं किं करोमि इति वादिनं निषीदेत इति अब्रुवं स्थातु सनिषादोस्ततो अभवत् तस्यो वंशास्तु नैषाधा गिरिकाननुगोचरः येन अहरत् जायमानो वेणु कलम समुल्लवनम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां चतुर्थस्कन्धे पितुचरिते निषादोत्पत्तिर्नाम चतुर्दशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां चतुर्थस्कन्धे पञ्चोदशोऽध्यायो प्रारम्भः। श्रीमैत्र उवाच अथो तस्सो पुनर्विप्रैरप्रोत्तस्समहीपते बाहुभ्यां मत्तमानाभ्यां मिथुनां समपद्धत। श्रीमैत्र उवाच अथो तस्सो पुनर्विप्रैरपुत्रस्समहीपते बाहुभ्यां मत्तमानाभ्यां मिथुनां समपद्धत। तद्दृष्ट्वा मिथुनं जातं ऋषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलां श्रीऋषयोऽचु एषो विष्णोर्भगवतो कला भुवनपावनि यञ्च लक्षा सम्भूतिः पुरुषस्वापायिनि अत्रो य प्रथमो राज्ञां पुमानो प्रथयिता यशो पिथुर्नाम महाराजो भविष्यति पितुश्रवः यञ्च देवी सुदती गुणभूषणभूषणम् अर्चिर्नामो वरारोहा पृथुमेवावरुन्धुतिः यञ्च देवी सुदती गुणभूषणभूषणम् अर्चिर्नाम वरारोहा पृथुमेवावरुन्धति एषो साक्षाद् हरेरंसो यातो लोकोरिरक्षया यञ्च तत्परा हि श्रीर्अनुयज्ञे अपायिनि एष साक्षाद् हरिरंसो याता लोकोरिरक्षया यञ्च तत्परा हि श्रीर्अनुयज्ञेऽनुपायिनि एष साक्षाद् हरिरंसो यातो लोकोरिरक्षया यञ्च तत्परा हि श्रीर्अनुयज्ञे अनुपायिनि। श्रीमैत्र उवाच प्रशंसन्ति स्म त्वं विप्रा गन्धर्वपवराजज्ञुः ममोचूषु मनोधारः सिद्ध्या नृत्यन्ति शस्त्रियः शङ्खो तुर्यो मृदङ्ग्याद्वा नेदुर्द्वन्द्वभयो दिवि तत्रो सर्वो उपाजुगमुर् देवर्षिर्पितॄणां गणः ब्रह्मा जगद्गुरुर्देवै सहाश्रितो सुरेश्वरै ब्रह्मा जगद्गुरुर्देवै संहृतो सुरेश्वरै वैन्यस्यो दक्षिणे हस्ते दृष्ट्वा चिन्यं गदाभृतः पादयोररविन्दञ्च त्वं वै मेने हरिः कलां जस्या प्रतिहतं चक्रम् अंशः स परमेष्ठिनः तस्याभिषेको आरब्धो ब्रह्मणैर्ब्रह्मवादिभिः अभिषेचो निकानि अस्मा आजर्हुः सर्वतो जनः सरित्समुद्रागिरयो नागा गावो खगामृगः दुःखीतिः सर्वभूतानि समाजर्हुरुपायनं सोऽभिषिक्तो महाराजः सुवाससः स्वादु अलङ्कृतः पत्न्यार्चिसा अलङ्कृता विदेजे अग्निरिवापर तस्मै जहारो धनदो हैमं रीर बरासनं वरुणः सलिलस्रावम् आतपत्रं शशिप्रभं तस्मै जहारधनदो हैमं वीरो वरासनं वरुणः सलिलस्रावो
मातपत्रम शशी प्रभम वायुश्चो व्यालभजने धर्म कीर्तिमयीं स्रजम इंद्र किरीटमुत्कृष्ट दंड्यम संयमनम जम ब्रह्मा ब्रह्ममयं वरमो भारती हारमुत्तमं हरिः सुदर्शनं चक्रं तत्पत्न्यो तत्पत्न्यो व्याहृतं श्रियं दशो चंद्रमसिं रुद्रः शतो चंद्रं तथाम्बिका दशो चंद्रमसिं रुद्रो शतो चंद्रम तथाम्बिका सोमो अमृतो मयान अशांस्तष्टारूपाश्रयं रथम दशो चंद्रमसिं रुद्रो शतो चंद्रम तथाम्बिका सोमो अमृतो मयान अशांस्तष्टारूपाश्रयं रथम अग्निराजगवं चापं सूर्यो रश्मिमया नियूनो भूपादुके योगो मयौ दौ पुष्पावलिम महान्यहम् अग्निराजगवं चापं सूर्यो रश्मिमया नियूनो भूपादुके योगो मयौ दौ पुष्पावलिमहान्यहम् नाट्यं सुगीतं बादित्रं अन्तर्ध्यानं चखेचरा ऋषयोश्चाशीषः सत्यः समुद्रो शङ्खोमात्मजम् सिन्धवः पर्वता नद्यो रथो वीथिर्महात्मनः सूतो अथो मागदो बन्दी त्वं स्तोतुम् उपतस्थिरे सिन्धवः पर्वता नद्यो रथो वीथिर्महात्मनः सूतो अथो मागदो बन्दीस्त्वं स्तोतुम् उपतस्थिरे स्तावकां स्थानो अभिप्रेतो पृथोर्वैन्नो प्रतापवानो मेघो निरहादया वाचा प्रहसन् इदम् अभुवृषि पृथुवाचो भो भो सूतो हे मागदो सौम्यो बन्दीन लोके अधुना स्पष्टो गुणस्व मे स्वात् किम् आश्रयो मे स्तवो एषो जज्जतां मयि अभुवनो वितथा गिरोव तस्माद् परोक्षे अस्माद् उपसृत्यानि अलं करिष्यतो स्तोत्रम् अपि वाच तस्माद् परोक्षे अस्माद् उपसृतानि अलं करिष्यतो स्तोत्रम् अपि व्योवाचः श्रोति उत्तमश्लोको गुणानुवादे सत्युत्तमो श्लोको गुणानुवादे जोग्गुप्सितं स्तवयन्ति सभ्यः महद्गुणानात्मनि कर्तुर्मीषः कौस् स्तावकै स्तावयते सतोऽपि ते अस्या अभावयिष्यन् इति विप्रलब्धो जनाभासं कुमतिर्न वेद प्रभवो हि आत्मनः स्तोत्रं जुगुप्सन्ति अपि विश्रुता ह्रीमन्तो परमोदारः पौरुषं वा विगर्हितम्
आर भयन्तु अविदिता भयन्तु अविदिता लोके भयन्तु अविदिता लोके भयन्तु अविदिता लोके श्रुता त्वापि बरीमभि भयन्तु अविदिता लोके श्रुता श्रुताद्यापि बरीमभि कर्मभिः कथम आत्मनम् गापोईश्वामो बालवत इति श्रीमद्भागवत महाप्रणय परमहंस संहितायां वैयासिक्यां चतुर्थ स्कंदे पितृचरिते पंचोदशो अध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्राणि परमहंस संहितायां वैयासिक्यां चतुर्थ स्कंदे षोडशो अध्यायो प्रारंभः। से मैत्रवाच इति ब्रुवाणं नृपतिं गायका मुनिश्चोदितः तुष्टुभूस्तुष्टमनसहस्तद्भागमृतसेवया। श्रीमैत्रवाच इति ब्रुवाणम् इति ब्रुवाणम् श्रीमैत्रवाच इति ब्रुवाणम् नृपतिम् गायका मुनिश्चोदितः तुष्टुभूस्तुष्टमनसहस्तद्भागमृतसेवया। नालम्बयम् ते महिमाननुवर्णयि नालम्बयम् ते महिमाननुवर्णयि वर्णनि जो देव वर्जो अवदतारुमायया। नालं नालम्बयम् नालम्बयम् ते महिमाननुवर्णने नालम्बयम् ते महिमानुवर्णने जो देवो वर्जो अवदतारुमायया। वेनाङ्गो यातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रमूर्धियः। नालम्बयम् ते महिमानुवर्णने जो देवो वर्जो अवदतारुमायया। वेनाङ्गया तस्यो च पौरुषाणि ते वाचस्पतीनामपि बभ्रमूर्धियः। अथापि उदारसवसो प्रीथोर्हरिः कलावतारस्यो कथामृताद्रितः। जथोपदेशं मुनिभिः प्रचोदिता श्लाघ्यानि कर्माणि वयं वितन्महि। एषो धर्मभृतां श्रेष्ठो लोकं धर्मे अनुवर्तयन् एषो धर्मभृतां श्रेष्ठो लोकं धर्मे अनुवर्तयन् गुप्ता च धर्मसेतूनां शास्त्रात्तत्परिपन्थिनां एषो वै लोकपालानां विवर्ते कस्तनो तनुः। काले काले यथाभागं लोकयोरुभयोर्हितम् एषो वै लोकपालानां विवर्ते कस्तनो तनुः। काले काले यथाभागं लोकयोरुभयोर्हितम् वशुकालो उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपनो सूर्योपाद विभुः। तिथिक्षत्यक्रमं तिथिक्षत्यक्रमं वैन्य उपर्याक्रामम् उपर्याक्रमतामपि तिथिक्षत्यक्रमं वैन्य उपर्याक्रमतामपि भूतानां करुणो शश्यद् आतानां खितिभित्तिनां। देवे अवर्षति असौ देवो नरो देवो वपुर्हरिः। कृच्छो प्राणः प्रजा हि एषो रक्षीष्वति अञ्जसे अञ्जस इन्द्रवत्। आपायायत्वसि अपा आपत्तयायसि आपत्तायति असौ आपत्तयति असौ आपत्तयति असौ लोकं बदनामृतमूर्तिना सानुरागावलोकेन विषादस्मितो चारुणा। ओपि ओप्यायाति ओप्पयायाति असौ ओपि आयायति ओपि ओप्यायति असौ लोकं बदनामृतो मूर्तिना सानुरागावलोकेन विषादस्मितचारुणा।
अव्यक्तो वत्मैषो निगूढ़ो कार्यो गंभीर विधा उपगुप्त विव अनंतो महात्मगुणैकधामा पृथुः प्रचेता इव संवृतात्मा दुरासदो दुर्विषहो आसन नो ओपि विदूरवत् दुरासदो दुर्विषहो आसन ओपि विदूरवत् नैवाभिभवितुं शक्यो बेनारणि उत्थितो अनलो अन्तर्बहिश्च भूतानां पश्यानो कर्माणि चारणै उदासीनो इवाध्यक्षो वायुरात्मेवो देहिनां नादण्डं दण्डयत्तेषो सुतोमात्मो दिशामपि दण्डयत्वात्मोऽयम् अपि दण्ड्यं धर्मोपथि स्थितः तस्याप्रतिहतं चक्रं प्रीथो रामानसचलात् तस्याप्रतिहतं चक्रं प्रीतो रामानसाचलात् वर्तते भगवानर्को यावत्तपति गोगणै रञ्जयिष्यति यल्लोकं मयमात्मभिचष्टित्वै रञ्जयिष्यति यल्लोकं मयमात्मभिचष्टित्वै अथामुमाहु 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 राजन् मनोरञ्जनकै प्रजः रञ्जयिष्यति यल्लोको मयमात्मो विचष्टितुहि अथामुम् आहु अथामुम् आहु राजानं मनोरञ्जनकै प्रजः धीरव्रतः सत्त्वसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्यः सर्वभूतानां मानदो दीनो वत्सलः मातृभक्तिः परोस्त्रीषु पत्न्याम् अर्धो इवात्मनः प्रजासु पितृवत्स्निग्धः किङ्करो ब्रह्मवादिनां देहिनामात्मोवत्पृष्टः सुहृदां नन्दिवर्धनः मुक्तो सङ्गो प्रसङ्गो अयं दण्डपाणि रसाधुषु अयं तु साक्षाद् भगवान् त्राधीशो कुटस्थात्मा कलयावतीर्ण यस्मिन् अविद्या रचितं निरर्थकं पश्यन्ति नानात्यम् अपि प्रतीतम् अयं तु साक्षाद् भगवान्स्त्राधीशः कुटस्थात्मा कलयावतीर्णः यस्मिन् अविद्यारोचितं निरर्थकं पश्यन्ति नानात्यम् अपि प्रतीयतम् अयं भुवो मण्डलो मोदयाद्रेर्गुप्तैकविरो नरदेवनाथो अस्थाय जैत्रं रथो मात्तचापो पर्येति ते दक्षिणतो यथार्कः अयं भुवमण्डलो मोदयाद्रेर्गुप्तैर्कविरो नरदेवनाथो अस्थाय जैत्रं रथमात्तचापो पर्येयिते दक्षिणतो यथार्क आस्थाय जैत्रं रथो मात्तचापो पर्येयिते दक्षिणतो यथार्क अस्मै निपालः कीलो तत्र तत्र बलिं हरिष्वन्ति शलोकपालः मंसन्तो एषां श्रियो आदिराजं
चक्रायुधम यद यशो उद्वरंतो अयम मोहिम गाम दुदुहे अधिराय प्रजापतिर्वित्तिकरः प्रजानम जो लीला जो लीलयाद्रीनो जो लीलयाद्रीनो सरास कच्चा भिन्दानो समाम गाममकरब्जथेन्द्रो अयम मोहिम गाम दुदुहे अधिराजः प्रजापतिर्वृत्तिकरः प्रजानम जो लीलाया अद्रीण जो लीलाया अद्रीण सरासो कच्चा भिन्दानो समाम गामम स गाममकराद जथेन्द्रो जो लीलया अद्रीण ससरासुकुच्चा भिन्दनो समाम गाम अकरोद यथेन्द्रो विस्फुर्जयन् आजगवम धनुः स्वयं जदाचरत् क्षाम विषज्जाजौ विस्फुर्जयन्नाजुगवम धनुः स्वयं जदाचरत् क्षाम अभिषज्जाजौ तदा निलिल्योर्दिशि दिश्यसन्तो तदा निलिल्योर्दिशि दिशि दिशि असन्तो लंगलम उद्दम यथामृगन्ध विस्फुर्ययत् नाजोगवम धनुः स्वयं जदाचरत् क्षामम खाम अभिषज्ज आजौ विस्फुर्ययन्नाजगवम धनुः स्वयं जदाचरत् क्षाम अभिषज्ज आजौ तदा निलिल्योर्दिशि दिशि असन्तो लांगलम उद्दम्य यथा मृगन्धः एषो अश्वमेधानो शतम् आजुहारो सरस्वती प्रादुर्भावी यत्रो आहारसिद्यस्य हयम् पुरन्दरः शतक्रतुश्चरमे वर्तमाने एषो सदमोपवने समित्तु सनत्कुमारं भगवन्तमेकम् आराधो भक्त्यालोभतामलम् आराधो भक्तालवतामलम् जज्ञानं यतो ब्रह्म परं विदन्ति एषो सदमोपवने समित्तु सनत्कुमारं भगवन्तमेकम् आराधो भक्त्यालवतामलम् जज ज्ञानम यतो ब्रह्म परम विदन्ति एषो सदमोपवने समेतो सनत्कुमारं भगवन्तमेकम् आराध्यो भक्त्यालवतामलं तज ज्ञानम यतो ब्रह्म परम विदन्ति तत्रो तत्तो गिरयः स्तास्ता इति विश्वत विक्रमः स्रोष्यति आत्मा स्त्रीता गाथा पृथुः पराक्रमः दिशो विजित्वा प्रतिरुद्धचक्रः सतेजसोत्पाटितो लोकक्षल्लः सुरासुरेन्द्रैरुपगीयमानं महानुभावो भवति पतिर्भुवः इति श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिकं चतुर्थस्कन्धे पृथुस्तवो नाम षोडशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिकं चतुर्थस्कन्धे सप्तदशोऽध्यायः प्रारम्भः श्रीमद् उवाच से मैत्रोवाच एवं स भगवान् वैन्यः ख्यापितो गुणकर्मविछन्दयमासतान् कामैः प्रतिपूज्याभिनन्द च ब्रह्मणो प्रमुखान् वर्णानो भृत्वा मत्यो पुरोदसः पौराणो जानोपदानो श्रेणिः प्रकीतिः समपूजयसि विदुर्वाच कस्माद्दधारो गोरूपं धरित्री
कस्मादो ददारो गुरुपम धरित्री कस्मादो ददारो गुरुपम धरित्रा बहुरूपिणी। श्री विद्रुवाचो कस्माद् दधारो गोरूपम धरित्रा बहुरूपिणी ज्वाम दुदोहो पृतुस्तत्रो को वत्सो दहनोंचकिम प्रकित्वा विषमा देवी प्रकित्वा विषमा देवी प्रकित्वा विषमा देवी कृता तेनो क्षमा कथम प्रकित्वा विषमा देवी कृतास्तेनो क्षमा कथम तस्यो मेद्यम हयम वेद कस्यो हेतोरपाहरत समत कुमार भगवतो सनत कुमारात भगवतो समत समत कुमारात भगवतो ब्रह्मनो ब्रह्मो विद्वमात समत कुमारात भगवतो ब्रह्मनो ब्रह्मो विदुत्वमात लब्ध्या ज्ञानम सविज्ञानम राजर्षि कां गतिम गतः जच्चान्नदपि जच्चान्नदपि कृष्णस्य जच्चान्नदपि कृष्णस्य भवेद् भगवतो प्रभो श्रवः सुश्रवसः पुण्यं पूर्वदेहो कथाश्रयं भक्तायो चानुरक्तायो तपो चाधक्षजस्य च वक्तुमर्हति यो दुह्योद्वै वक्तुम अर्हसि जो अदुह्यै वैन्यरूपेण गामिमान् भक्तायो चानुरक्तायो तबो चादुख्यजस्य च वक्तुम अर्हसि यो अदुह्यैर् वैन्यरूपेण गामिमान् श्रीसूत उवाच चोदितो वेणु श्रीसूत उवाच श्री सुतवाचो चोदितो विदुरेन्नैवं श्री सुतवाचो चोदितो विदुरेन्नैवं वासुदेवो कथां प्रति श्री विदु श्री सुतवाचो चोदितो विदुरेन्नैवं वासुदेवो कथां प्रति प्रशस्यो त्वं प्रीतमाना मैत्रियोः प्रत्यभाषतो श्री मैत्रुवाचो यथाभिषिक्तः पृथुरंगो श्रीमत्रुवाचो जदाभिषिक्त पृथुरंगो विप्रैरामंत्रितो जनतायाश्च पालः श्रीमत्रुवाचो जदाभिषिक्त पृथुरंगो विप्रैरामंत्रितो जनतायाश्च पालः प्रजानिरन्नेखितिपृष्टो एतो खुत्खामदेहा पतिमब्बोचन् वयं राजन् जठोरेणा अवितप्ता वयं राजं जठोरेण अवितप्ता यथाग्निना कठोरस्तेन वृक्षः त्वाम् अद्य यातः शरणं शरण्यं जो साधितो वृत्तिकरो पतिर्न तन्नो भवानि हतु रातो वे अन्यं तन्नो भवानि हतु रातो वे अन्यं क्षुधार्दितानां नरदेवदेव जावन्यो नङ्क्षामहो जावन्यो नङ्क्षामहो जावन्यो नङ्क्षामहो उयोज्झितोर्या जावन्यो नङ्क्षामहो जावन्यो नङ्क्षामहो उयोज्झितोर्या वार्तापति स्वं कीलो लोकपालः श्रीमत्रवाजो पृतुः प्रजानं करुणं निशम्य परिदेवितं श्रीमत्रवाचो पृतुः प्रजानं करुणं निशम्य परिदेवितं श्रीमत्रवाजो पृतुः प्रजानं करुणं निशम्य परिदेवितं दीर्घं दद्धे कुरुश्रेष्ठो निमित्तं सो अनुपद्यत इति व्यवसितो बुद्ध्या प्रगृहीतो सरासन संदधे विशिखं भूमिः क्रुद्धोऽस्ति पुरः यथा वेपमाना धरणी निशम्मोदायुधञ्च तं वेपमाना धरणी निशम्मोदायुधञ्च तं गौः
सत्यो गो सत्यो पद्रवत भीता मृगीवो मृगयोर्दुता श्री मैत्रोवाचो पृतुः प्रजानं करुणं निशम्यो परिदेवितं दीर्घो दद्धि कुरुश्रेष्ठो निमित्तं सो अन्नपद्धतो इति व्यवोषितो बुद्ध्या प्रगृहीत सरासनः सन्दधे विशिखं भूमेः क्रुद्धो स्त्री पुरहा यथा प्रवेहमाना धरणी निशम्यो दायुधं च तं गौ सत्योपद्रवद्भिता मृगीवो मृगयोर्दुता तमन्नो धावत् तद्वैन्नो कूपितो अत्यारुणे क्षणः सरं धनुषि सन्धायो यत्र यत्रो पलायते सा दिशो विदिशो देवी रोधसि चान्तरं तयो धावन्ति तत्रो तत्रैनं ददर्शनायु ददर्शनाुद्धतायुधं ददर्शानुद्धतायुधं लोकेनाबिन्दतोत्राणं लोकेनाबिन्दतोत्राणं वैन्यात् मृत्योरिव प्रजः त्रस्ता तदा निबभ्रीतहृदयेन दूयता उवाचो च महाभागं धर्मो ज्ञापन वत्सल उवाचो च महाभागं धर्मो ज्ञापन वत्सल त्राही ममापि भूतानां पालने अवस्थितो भवान् स त्वं जिघांससि कस्माद् दीनानां अकृतकिलबिषाम् अहनिष्वत् कथं जोसा धर्मज्ञ इति जो मतः प्रहरन्ति न वै स्त्रीषु कृतागोषु अपि यन्तवः किमुतो त्वद्विधारायन् करुणादीनवत्सलः मां विपट्टाजरं नावं यत्रो विश्वं प्रतिष्ठितं नात्मानञ्च आत्मानञ्च प्रजाश्चेमः कथमोऽसि धास्यसि मां विपट्टाजरं नावं यत्रो विश्वं प्रतिष्ठितम् आत्मानञ्च प्रजाश्चेमः कथम् अम्बसि धास्यसि श्रीपितुर्वाच वसुधे त्वं वदिष्यामि श्रीपितुर्वाच वसुधे त्वं वदिष्यामि मच्छासनो परन्मुखीं भागं बर्हिषीया बृङ्क्ते न तनुति च नो वसु जवसं जगदि अनुदिनं नैव दुग्धौ धसंपयोः जवसं जगदि अनुदिनं नैव दुग्धौ धसंपयोः तस्यामेव हि दुष्टायां दण्डो नात्रो न शस्यति त्वं खलु औषधीबीजानि प्राक्सिष्टानि स्वयंभुवा न मुञ्चोषि आत्मरुद्धानि मामवगायो मन्दधि अमुषां खुत्परीतानाम् आर्तानां परिदेवितं समयस्वामी मद्वानैर्भिन्नायांस्तवो मेधसा अमुषां खुत्परीतानाम् आर्तानां परिदेवितं समयस्वामी मद्वानैर्भिन्नायास्तवो मेधसा पुमानो योषिद उतो क्लीबो आत्मो संभावनो अदमः
पुमानो यसिद उतो क्लीवो आत्मो संभावनु अदम भूतेषु निरनुक्रोशो नृणाम जद बधु अवदः त्वाम स्तब्धाम दूर्मदाम नित्वा मायागाम तीलसह शरै त्वाम स्तब्ध्याम दूर्मदाम नित्वा मायागाम मायागाम तीलसह शरै आत्मयोगो बले नेमा धारयिष्यामि अहम् प्रजा एवं मन्नु मयिं मूर्तिम् एवं मन्नुमयं मूर्तिं कृतान्तमिवो बिभ्रतं प्रणोता प्राञ्जलि प्राहु मही संजात बेपथुसि पृथ्वीरुवाचो नमः परस्मै पुरुषाय मायया भिन्नस्तो नाना तनो वे गुणात्मने नमः स्वरूपानुभवेन निर्धूतदब्बक्रियाकारको बिर्बमोर्मयि जेनाहम आत्मायोतनम जेनाहम जेनाहम आत्मायोतनम विनिर्मिता धात्रा यत्रो अयम गुणसर्ग संग्रहो स एव मां हन्तु मुदायुधा षडाढ़ उपस्थितो अन्यम शरणम कमाश्रये ज एतद् आदौ अवसृजत् चराचरं स मायया आत्माश्रयाया वितर्कया तयैवोऽसौ अहं किलो गोप्तु मुद्दतो कथं नु मां धर्मो परो जिगांससि नूनं बतीशस्य समीहितं नूनं बतीशस्य समीहितं जनैस्तन्मायया दुर्जयाया कृतात्मभिः नूनं बतीशस्य समीहितं जनैस्तन्मायया दुर्जयाया कृतात्मभिः न लक्षते यस्तु अकरद् न लक्षते यस्तु अकरद् अकारयत जो अनेक एकः परतश्च ईश्वरः सर्गादि जो अस्यानु रुणाधि सर्गादि जो अस्यानु रुणाधि सर्गादि जो अस्यानु रुणाधि सर्गादि जो अस्यानु रुद अनु रुणाधि सर्गाणि जो अस्यानु रुणद्धि शक्तिभिर्द्रुव्यक्रियाकारकोश्चेतनात्मभि तस्मै समुन्नद्धो निरुद्धशक्तये नमः परस्मै पुरुषाय वेदसे सवै भवानात्मो विनिर्मितं जगद्भूतेन्द्रियान्तो करणात्मकं विभु संस्थापयिष्यन् अजो मां रसातलात् उभूच्चहार अम्बो आदिशूकरः अपाम उपस्थे मही नाव्यवस्थिता प्रजा भवान्यद्यो रिरक्षीषु किलो सवीरमूर्ति समधराधरो सवीरमूर्तिः
समो समद्भूधराधरो सवीरमूर्ति समबोधराधरो सवीरमूर्ति समबोधराधरो जो मां पयोसी उग्रो सरोजिगांससि नूनम जनैर् नूनम जनैरिहितो मीशा मीशो मीश्वराणां नूनम जनै नूनम जनैरिहितमीश्वराणाम् अस्माद् विधोहि स्तद्गुणो सर्गमायया नूनम जनैरिहितमीश्वराणाम् अस्माद्विधोहि स्तद्गुणो सर्गमायया न ज्ञायते मोहितो चित्तो वत्मभिस्तेभ्यो नमो वीरजसस्करेभ्यो इति श्रीमद्भागवत महापुर परमहंस संहितायां भैयासिक्यां परमहंस संहितायां भैयासिक्यां चतुर्थ स्कंदे पितृचरिते धरा निग्रह नाम सप्तदशोध्याय समाप्त अथो श्रीमद्भागवत महापुर परमहंस संहितायां भैयासिक्यां चतुर्थ स्कंदे अष्टादशोध्याय प्रारंभ से मैत्रुवाच इत्थं पृथुम अविष्टु यरुषा प्रस्फुरिताधरम श्रीमैत्रुवाच इत्थं पृथुम अविष्टु यरुषा प्रस्फुरिताधरम पुनराहवनीर्भिता संस्तव्यात्मनमात्मन संयच्छाभिभो मन्युं निबोधो श्रावितञ्च मे सर्वतः समा सर्वतः सारम् अदत्ते यथा मधुकर बुधा अथो श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिक्यां चतुर्थस्कन्धे अष्टादशोऽध्याय प्रारम्भः श्रीमैत्रुवाच इत्थं पृथुम् अविष्टु यरुषा स्फुरिताधरम् पुनराहवनीर्भिता संस्तव्यमात्मनमात्मना संयच्छाभिभो मन्युं निबोधो श्रावितञ्च मे सर्वतः सारम् अदत्ते यथा मधुकर बुधः अस्मिन् लोके अथोवामस्मिन् मुनिभिस्तत्त्वदर्शिभिः दृष्टा योगः प्रयुक्ताश्च पुंसां श्रेयो सिद्धये तानातितिष्ठति तानातितिष्ठति सम्यग् उपायनो पूर्वोदर्शितानो अवरहो श्रद्धयो पीतो उपेयानो बिन्दति अन्यसा तानानाद्रितो यो विद्वान् अर्थान् अरोहति स्वयं तान् अनाद्रितो यो विद्वान् अथानम् आरभति स्वयं तस्यो व्यभिचरन्ति अर्था आरभ्याश्च पुनः पुनः पुरा स्रष्टा ओषोधयो ब्राह्मणा या विसाम्पति भूयमाना मया दृष्टा अशद्भिरद्रितो व्रतै अपालितानाद्रिता च भवद्भिर्लोकपालकै अपालितानाद्रिता च भवद्भिर्लोकपालकै चौरीभूते अथो लोके अहम् ज्ञानार्थे अग्रसमोषधि अपालितानाद्रिता च भवद्भिर्लोकपालकै चौरीभूते अथो लोके अहम् यज्ञार्थे अग्रसम् औषधिः नूनम् ताभिरुदः क्षीणामयि कालेन भूयसा नूनम् ताभिरुदः क्षीणामयि कालेन भूयसा तत्रो दृष्टेन योगेन भावानादातुम् अर्हति नूनम् ताभिरुदः क्षीणामयि कालेन भूयसा तत्रो दृष्टेन योगेन भवानादतुम् अर्हति वत्सं कल्पयो मे वीरो जेनाहं वत्सलास्तवो वत्सं कल्पयो मे वीरो जेनाहं वत्सलास्तवो धोक्षे क्षीरो मयानो कामाननु रूपञ्च दोहनम् वत्सं कल्पयो मे वीरो
वत्सम कल्पयो मे वीरो जेन अहम वत्सलास्तव धोक्षे क्षीरो मयानो कामान अनुरूपंचो दोहनम दुग्धारंचो महाबाहु भूतानां भूतभावन अन्यम इप्सितो मुर्यो स्वाद भगवान वंचते यदि अन्यम इप्सितोर मुर्यस्वत् भगवानो वंचते यदि समांच कुरु माम राजन देवो वृष्टं यथापयः समांच कुरु माम राजन देवो वृष्टं यथापयः अपोर्तावपि भद्रं ते उपावर्ते त्वमे विभो समां च कुरु मां राजन् देववृष्टं यथा पयुः अपर्तौ ओपि समानं च कुरु मां राजन् देववृष्टं यथा पयुः अपर्तौ ओपि भद्रं ते उपावर्ते त्वमे विभो इति प्रियोहितं वाक्यं भूव आदाय भूपतिः वत्सं कृत्वा मनुं तानो अदोहुवत् सकलौषधि तथा परे च सर्वत्रो सारम आददे बुधः ततो अन्ये च यथा कामं दुदुः पृथुभावितं ऋषयो दुदुहुर्देवीम् इन्द्रियेषु अथो सत्तमा ऋषयो दुदुहुर्देवीम् इन्द्रियेषु अथो सत्तमः वत्सं बृहस्पतिं कृत्वा पयोच्छन्दोमयं शुचि कृत्वा वत्सं सुरगण इन्द्रं सोमं मधुहन कृत्वा वत्सं सुरगण इन्द्रं सोमं अधुहन हिरण्मयेन पत्रेण बिरिजामोजो बलं पयोः दैत्येयादानुवा वत्सं प्रह्लादम् असुरर्षभं विधायो दुदुहुर्क्षीरो क्षीरोमयुः पात्रे सुरासवं गन्धर्वाप्सरसोऽधुक्षण पात्रे पद्ममये पयुः गन्धर्वाप्सरसोऽधुक्षण पात्रे पद्ममये पयुः वत्सं विश्वावसु कृत्वा गन्धं मधुशशोभगं वत्सेन पितरो अर्जुना वत्सेन पितरोर्जम्ना क्यव्यं क्षीरमधुक्षतो आमपात्रे महाभागश्रद्धया साध्वदेवतः प्रकल्पो वत्सं कपिलं सिद्धः संकल्पो नामयिं प्रकल्पो वत्सं कपिलं सिद्ध्या संकल्पनामयीं सिद्धिं नभोऽसि विद्वान् च ये च विद्वाधरादयोः अन्ये च मायिनो मायाम् अन्तर्ध्यानाद्भुतात्मनं मयं प्रकल्पो वत्स्वस्ते दुदुहुर्धारुणामयीं जक्षो रक्षांसि भूतानि पिशाचापिशीतासना जक्षो रक्षांसि भूतानि पिशाचः पिशीतासनः भूतेशो वत्सा दुदुहुर्कपाले खतजासवं तथा अहोयो दन्दशूका सर्पा नागाश्चो तक्षकं विधायो वत्सं दुदुहुर्बीलपात्रे विशोपयः पशवो जवसं क्षीरं वत्सं कृत्वा च गोवृषं अरण्यपात्रे चाधुदुक्षन् वत्सपो जवसं क्षीरं वत्सं कृत्वा च गोभृशम् अरण्यपात्रे चाधुदुक्षन् मृगेन्द्रेण च दंक्षिणः क्राव्याद्या प्राणिनः क्रव्यं दुदुः स कलेवरे सुपर्णवत्स्या विहगाश्चरञ्चाचरमेव च बटो वत्स्याश्च तरवः पृथग्रसोमयं पयोः बटो वत्स्याश्च तरवः
पृथग्रसो मयं पयो गिरयो हिमो बद्वत्सा नाना धातुनो ससानुषु सर्वे सर्वे समुक्षवत्सेन सर्वे सर्वे समुक्षवत्सेन शेषे पात्रे पृथक् पयो सर्वकामोधुगां पृथ्वीं दुदुहु पृथुभावितं एवं पृथादयो एवं पृथ्वादयो पृथ्वीं पृथ्वीं अन्यादासन्नमात्मनः एवं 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 पृथ्वादयो पृथ्वीं पृथ्वीं अन्यादः स्वन्योमात्मनः दोहो वत्स्यादि भेदेन क्षीरभेदं कुरुद्वह ततो महीपतिः पीतः ततो महीपतिः पीतः सर्वकामो धुगां पृथु दुहितृत्वे चकारमेमं दुहितृत्वे चकारेमं प्रेम्णा दुहितिवत्सलः ततो महीपतिः प्रीतः सर्वकामो धुगां पितु दुहितृत्वे दुहितृत्वे चकारेमं प्रेम्णा दुहितिवत्सलः चूर्णयंशो धनुष्कट्या चूर्णयंशो धनुष्कट्या गिरीकूटानि राजराट भूमण्डलमिदं वैन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वैन्यः प्रजानां मृत्युदः पिता निवासानो कल्पयाञ्चक्रे तत्र तत्तु यथार्हत ग्रामानुपूरः पत्यानि दुर्गानि विविधानि च दोषानो व्रजानो सशिबिरान् शिबिरानो शिबिरा शिबिरानाकरानो खेटुकरवाटन ग्रामानो पुरः पत्वानि दुर्गानि विविधानि च घोरानो व्रजानो सशिबिरो निकरानो खेटुकरवाटान प्राको पृथोरिहो नैवैषा प्राको पृथोरिहो निवैषा पुरो ग्रामादि कल्पना यथा सुखं वदन्ति स्म यत्रो तत्र तत्रा कुतो भयः इति श्रीमद्भगवद्गीतायां वैयासप्तं चतुर्थस्कन्धे पृथोर्दोः पृथोर्दोः नामाष्टादशोऽध्यायः समाप्तः इति श्रीमद्भागवत महाप्रभुपरमहंससंहितायां वैयासिकां चतुर्थस्कन्धे पृथोर्दोः नामाष्टत अष्टादशोऽध्यायो समाप्तः अथो श्रीमद्भागवत महाप्रभुपरमहंससंहितायां वैयासिकां एकोनविंशोऽध्यायः चतुर्थस्कन्धे एकोनविंशोऽध्यायः प्रारम्भः श्रीमैत्र उवाच श्रीमैत्रुवाच अथादीक्षतो राजर्षिर्हयमेतसतेन स ब्रह्मावर्ते मनः क्षेत्रे यत्रो प्राचीः सरस्वती तदभिप्रेतो भगवान् कर्माति स्वयमात्मनः शतक्रतुर्न मामृषे पृथोर्यज्ञो महोत्सवं यत्रो यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः अन्नो भूयतो सर्वात्मा सर्वलोको गुरुः प्रभु अन्नीतो ब्रह्म सर्वाभ्याम् अन्नीतो ब्रह्म सर्वाभ्याम् लोकपालै सहानुगै उपगीयमानो गन्धर्वैर्मुनिभिश्चाप्सरोगणै सिद्ध्या विद्वाद्धरा दैत्या दानुवागुह्यकादयोः सुनंदनंद प्रमुखः पार्षद प्रपरा हरिः सिद्ध्या विद्वाधरा दैत्वा दानुवा गुज्जकादयोः सुनंदनंद प्रमुखः पार्षद प्रपरा हरिः कपिल नारदो दत्तो योगेशः सनकादयोः कपिलो नारदो दत्तो जुगे जुगे सहा सनकादयो
तन्वियोर भगवता तन्वियोर भगवता जे च तत्सेवनोत्सुकः यत्रो धर्मदुगा भूमिः सर्वकामो दुगा सति दुग्धीष्माभीप्सितान् अर्थानो यजमानस्य भारत उयुः सर्वरसानुनद्धः खिरो दध्यन्नगोरसानु उहु सर्वोरसानो नद्यः क्षीरोदध्यन् नगोरसान् तरवो भूरिर्वर्मणः प्रासूयन्तो मदुच्युत सिन्धवो रत्ननिकरानो गिरयो अन्यो चतुर्विधम् उपायानो उपायरहु उपायनम उपायरुहुर सर्वलोकः सपालका इति चाधक्षजे शस्य प्रीतोस्तत् परमोदयम् असूयनो भगवान् इन्द्रः प्रतिघातम् अचीकरत् चरमेनाश्वमेधेन यजमाने यजुस्पतिं वैन्नेयज्ञपशुं स्पर्धन् उपबाहो तिरोहितः चरमेनाश्वमेधेन यजमाने यजुस्पति वैन्नेयज्ञपशुं स्पर्धन् अपोबाहो तिरोहितः तम पैत्रीर्भगवान् ऐच्छत् तरमानं विहाय सा आमुक्तमिव पाशन्यं जो अधर्मे धर्मविभ्रमः उत्त्रीणा चोदितो हन्तुं पृथुपुत्रो महारथः अन्नधावत संक्रुद्ध तिष्ठति चाबुभृत् त्वं तादृशाकृतिं भिक्षो मेने धर्मं शरीरिणं जटिलं भस्मना छन्यं तस्मै बाणं न मुञ्चति त्वं तादृशाकृतिं भिक्षो मेने धर्मं शरीरिणं जटिलं भस्मोनावच्छन्यं तस्मै बाणं न मुञ्चति बधाद् निभृत्वं त्वं भूयो हन्तो भे अत्रि चोदितात् बधाद् निभृत्वं त्वं भूयो हन्तो भे अत्रि चोदितात् जहि यज्ञहन्ता तो महेन्द्रं विबुधाधमम् एवं वैन्यसुतः प्रक्तः स्तरमानं विहाय सा अन्नद्रवत् अतिक्रुद्धो गिद्धराल इव रावणं सोऽस्यं रूपञ्च तद्हित्वा तस्मा अन्तर्हितः सराटो वीरः सपशुमादायो पितुर्यज्ञम् उपेयमानो तत्तशोचाद्भुतं कर्म विचक्षो परमर्षयो नामो धेयं ददुस्तस्मै विजितस्सो इति प्रभो उपसृज्यो तमहस्तीव्रं जहारौ अस्यं पुनर्हरिः चशालो युग्पतश्छन्नो हिरण्यरसनं प्रभ्रिभु चासलोजुपतश्छन्नो हिरण्यरसनं विभुः उपसृज्य त्वामस्तिव्रं जहारस्यं पुनर्हरि चसालोजुगपश्छन्नो हिरण्यरसनं विभुः उत्त्रिः सन्दर्शयामासु तरमानं विहायसा कपालखट्टाङ्गधरं वीरो कपालो
कपालो खट्यांगो धरम वीरो नैन नैन मधावत। उपसृज्य तमस्तीव्रम जहारसं पुनर्हरि चासलोजुपतश्चन्न हिरण्यरसनं विभुः अत्रिः सन्दर्शयामासो तरमानं विहाय सा कपालो खट्यांगधरं वीरो नैनं मधावत। अत्रेणाचोदितस्तस्मै सन्दधे विशिखं रुषा सोऽस्यं रूपं च तद्हित्वा तस्मा अंतरहितः सराटो वीरस्यास्यम् उपादायो पितुर्यज्ञमथा ब्रजत् तदवद्धं हरेरूपं जगृहुर्ज्ञानो दुर्बलः यानि रूपाणि जगृहे इन्द्रो हयो जिहिर्षया तानि पापस्यो षण्ड्यानि लिङ्गं षण्डो मिहोच्यति एवम् इन्द्रे हरति अस्यं वैनजज्ञो जिघंसया तद्गृहीतो विशिष्टेषु पसंडेषु मतिर्निनाम धर्म इति उपधर्मेषु नग्नरक्तोपटादिषु प्रायेण सज्जति व्रांता पेशलेषु च वग्निषु तदभिज्ञायो भगवान् पृथुः पृथुपराक्रमः इन्द्राय कुपितो बाणम् आदत्तोद्धतकार्मुकः त्वं मृत्युयः शक्रुवधाभिसन्धितं विचक्षो दुष्प्रेक्षम् असज्जो रंहसं निवारयामासु असुरो निवारयामासूरहो त्वं मृत्युयः शक्रोबधाभिसन्धितं विचक्षो दुष्प्रेक्षम् असज्जो मंहसं निवारयामासूरहो महामति न युञ्जति अत्रान्नवध प्रचोदितात् वीरं मरुत्वान्तर्मिहार्थनाशनं वयं मरुस्त्वान्तर्मिहार्थनाशनं नाशनो वयं मरुत्वान्तर्मिहार्थनाशनं अहवामहि तत्सवसा हतोक्तीशम् वयं मरुः स्वान्तर्मिहार्थनाशनं हवामहि त्वत्सवसा हतोक्तीशम् वयं मरुः स्वान्तर्मिहार्थनाशनं हवामहि त्वत्सवसा हतोक्तीशम् अजातजामोपहारैरनन्तरं प्रहस्यो राजनो जुषो जुहमाभूते अहितं वयं मरुतो अन्तर्मिहार्थनाशनं हवामहि तत्सवसा हतोत्तीशम् अजातजामोपोहवैरनन्तरं प्रसज्जो राजनो जुहवामोति अहितम् इत्यामन्त्रो
इति आमंत्रो इत्यामंत्रो क्रतुपतिम इत्यामंत्रो क्रतुप्रतिम विदुरास्वर इति जोहरुषा इत्यामंत्रो क्रतुपतिम विदुरास्वर इति जोहरुषा इत्यामंत्रो क्रतुपतिम विदुरास्वर इति जोहरुषा इत्यामंत्रो क्रतुपतिम विदुरास्वर इति जोहरुषा स्रग स्रग हस्तानो जुहवतो अभ्येतो स्वयंभू प्रत्यसेदत न बद्धो भवतामिन्द्रो यद्यज्ञो भगवत्तनु न बद्धो भवताम इन्द्रो यद्यसो यद्यज्ञो भगवत्तनु न बद्धो भवताम इन्द्रो यद्यज्ञो भगवत्तनु यम जिघांससम न बद्धो भवतामिन्द्रो यद्यज्ञो भगवत्तनु यम जिघांसाथो यज्ञांसाथो यज्ञेन जस्यष्टास्तनभोसुरः तदीदं पश्यतु महद्धर्मव्यतिकरं दीयः इन्द्रेण अनुष्ठितं राज्ञः कर्मैतद्विजिघांसता तदीदं पश्यतु महद्धर्मव्यतिकरं दीयः इन्द्रेण अनुष्ठितं राज्ञः कर्मैतद्विजिघांसता पृथुकीर्तेः पृथुर्भूयात् तर्हि एको न शतक्रतुः अलं ते क्रतुभिः सिष्ट्वैर्यद् भवान् मक्षधर्मवित् नैवात्मनि महेन्द्रायो रोषो मर्हतु मर्हसि उभौ अपि हि भद्रं त उत्तमश्लोको विग्रहो मास्मिन् महाराजकृतः स्म चिन्त्यां निशामयास्तदवचो आदृतात्मा मास्मिन् महाराजो कृतः स्म चिन्त्यां निशामयास्तद्वचो आदृतात्मा यद्धायतो दैवहतं तनु कर्तुं मनोऽतिरुष्टं विशति तम अन्धं क्रोतुर्विरमतामेषो देवेषु दुर्भग्रह धर्मो व्यतिकरो यत्रोपासन्द्वैरिन्द्रो निर्मितै एभिरिन्द्रोपसंसृष्ट्वैर्पाषण्डैर्हरिभिर्जनम् ह्रियमानं विचक्षैनं यस्ते यज्ञध्रुप् अश्वम् उट एभिरिन्द्रोपसंसृष्ट्वैर्पाषण्डैर्हरिभिर्जनम् ह्रियमानं विचक्षणैनं जस्ति यज्ञध्रु अश्वमूट भवानो परित्रातुम् इहावतीर्णो धर्मं जनानां समयानुरूपम् भवानो परित्रातुम् इहावतीर्णो धर्मं जनानां समयानुरूपं बेनापोचारात् अवलुप्तमद्दो तद्
देहो तो हो विष्णु कला शिव भिन्न भवानो परित्वातुर मिहावतीर्णो धर्मम जनानाम समयानुरूपम समयानुरूपम बेना पुचाराद अवलुप्तो मद्दो यद्देहो विष्णु कला असी वैन सत्वं विमिश्वासो भवं प्रजापति संकल्पन भवानो परित्रातुं यहावतिर्न धर्मं जनानं समयानुरूपं बेनापचाराद अवलुप्तमद्दो तद्देहतो विष्णुकला उसी वैन्यो सत्वं विमिश्वासो भवं प्रजापति संकल्पनं विश्वसृजां पिपिप्रिहि वैन्द्रिंच मायां उपोधर्मो मातरं प्रचंडो पाषंडो पथं प्रभोजहि सिमित्रवाचो इत्थं स लोकगुरुना समादिष्टो सिमित्रवाचो इत्थं स लोकगुरुना समादिष्टो विशांपतिः सिमित्रवाचो इत्थं स लोकगुरुना समादिष्टो विशांपतिः अथाचो कृत्वा वात्सल्यं मघोनापि च सन्दधि कृताभो भृतस्नानं पृथ्वी भूरिकर्मणि वरानो दुदुस्ते वरदा जेताद्बहिर्षि तर्पिता विप्रहा सत्यासी सतुष्टः श्रद्धया लब्ध दक्षिणः आशिषो जुजुजु खत्तारादि राजायो सत्कृता तया हूता महाबाहो सर्व एव समागतः पूजिता दानमानाभ्यां पितृदेवर्षि दानुवः इति श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिक्यां चतुर्थस्कन्धे पितृ विजये एकोनविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंसा संहितायां वैयासिक्यां चतुर्थस्कन्धे विंशोऽध्यायः प्रारम्भ श्रीमैत्रुवाचो भगवानोऽपि वैकुण्ठः साकं मघोवता विभुः यज्ञपतितुष्टो यज्ञभोगतमभाषत्वम् अभाषत श्रीमैत्रुवाचो भगवानोऽपि वैकुण्ठः स्वाकं मघवता विभुः यज्ञैर्यज्ञपतितुष्टो यज्ञभूकोतम् अभाषत भगवान् वाच एष ते अकार्षित् भङ्गं हयमेदो सतसः क्षमापयोतो आत्मानम् अमुशोकन्तुमर्हसि सुधियो साधवो लोके नरदेवो नरोत्तमा नाभिद्रुह्यन्ति भूतेभ्यो जर्हि नात्मा कलेवरं पुरुषा यदि मह्यन्ति तादृशा देव मायाया श्रमो एव परं यातो दीर्घया वृत्तसेवया अतः कायमिमं विद्वाम् अविद्या कामकर्मभिः आरब्धो इति नैवास्मिन् प्रतिबुद्धो नु सज्जति असंशक्तः शरीरे अस्मिन् मुन्यो उत्पादिते गृहे आपत्ते द्रविणे वापि ककुर्यात् ममतां बुधः एकः शुद्धो स्वयं ज्योतिर्निर्गुणो असुगुणाश्रयः सर्वगो अनावृतः साक्षी निरात्मा आत्मा आत्मनः परः एकः शुद्धो स्वयं ज्योति निर्गुणो असौ गुणाश्रयः सर्वगो अनावृतः साक्षी निरात्मा आत्मा आत्मनः परः
एवं संतमात्मनम आत्मस्तम वेद पुरुष नाज्यते प्रकृतिस्थ योगी तद्गुण स मयि स्थित यो यधर्मेण मां नित्यं निरासी श्रद्धयान्वितः भजते सनकैस्तस्यो मन राजन् प्रसीदति यः सधर्मेण मां नित्यं निरासी श्रद्धयान्वितः भजते सनकैस्तस्यो मनो राजन् प्रसीदति परित्यक्तगुणः सम्यक् दर्शनो विशदाशयुः स्वान्तिं मे समवस्थानं ब्रह्मो कैवल्यमश्नुते उदासीनं मिबाध्यक्षं उदासीनं मिबाध्यक्षं द्रव्यज्ञानो क्रियात्मनं कुटस्थं इमं आत्मनं कुटस्थं इमं आत्मनं यो वेदाप्नोति सो अभवम् भिन्नस्य लिंगस्य गुणो प्रवाहो भिन्नस्य लिंगस्य गुणो प्रवाहो द्रव्यक्रियाकारको चेतनात्मनः भिन्नस्य लिंगस्य गुणो प्रवाहो द्रव्यक्रियाकारको चेतनात्मनः दृष्ट्वासु संपत्सु विपत्सु सुरयो न विक्रियन्ते मयि भद्रसौविदा समः समानोत्तमो मध्यमं माधवं समः समानोत्तमो मध्यमाधमः सुखे च दुःखे च जितेन्द्रियाशयोः मयोपोक्लप्त्याखिलोकसंयुतो विदत्स वीराखिलोको रक्षणं श्रेयः श्रेयः प्रजापालनमेव श्रेयः प्रजापालनमेव राज्ञो श्रेयः श्रेयः प्रजापालनमेव राज्ञो यत् संपोराये श्रेयः प्रजापालनमेव राज्ञो यत् संपोराये सुकृतात् षष्ठमंसं श्रेयः प्रजापालनमेव राज्ञो यत् संपोराये सुकृतात् षष्ठमंसम् अर्हत्यान्यथा हृतपुण्यः प्रजानाम् अरक्षिता करोहारो अघोमति श्रेयः प्रजापालनमेव राज्ञो यत् सम्पराये सुकृतात् षष्ठमंसम् श्रेयः प्रजापालनमेव राज्ञो यत् संपराये सुकृतात् षष्ठमंस श्रेयः प्रजापालनमेव राज्ञो यत् संपराये सुकृतात् षष्ठमंसम् हर्तान्यथा हृतो पुण्यः प्रजानम् अरक्षितो करोहारो अघमत्वि हर्तान्यथा हृतो पुण्यः प्रजानम् मरक्षिताः करो हारो अघमति एवं दिजग्रानो मतानुवृत्तो धर्मो प्रधानो अन्नतमो अविदास्ता एवं दिजग्रानो मतानुवृत्तो धर्मो प्रधानो अन्नतमो अविदास्या हर्षेन कालेन गृहो उपयातानो दृष्टासि सिद्ध्याननु रक्तलोकः वयं च मत्कञ्चनो मानवेन्द्रो वृणीष्योति अहं गुणशीलजन्त्रितः नाहं मखोर्वै सुलभस्तपोभिर्जोगेन वा यत्समुचित्तवर्ति से मैत्रोवाच स इत्थं लोकगुरुणा विश्वकसेनेन विश्वजित् श्रीमत्रुवाच स इत्थं लोकगुरुणा विश्वकसेनेन विश्वजित् अनुशासितो आदेशं शिरसा जगृहे हरेः श्रीमत्रुवाच स इत्थं लोकगुरुणा विश्वकसेनेन विश्वजित्
अनुशासितो आदेशं शिरसा जगृहे हरे स्पृशन्तं पादयोः प्रेम्णा विदितं सेनो कर्मणा शतक्रतुं परिसज्जो विद्वेषं विससर्यः भगवानथि भगवानथि विश्वात्मा पृथूनो उपोहृतारहण भगवानथि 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 विश्वात्मा पृथूनो उपोहृतारहण समुज्जिहान या भक्त्या गृहीतो रणाम्बुयः प्रस्थानाभिमुखो ओपि एनम अनुग्रहो विलंबितः प्रस्थानाभिमुखो ओपि एनम अनुग्रहो विलंबितः पश्यन् पद्मोपलाशाक्षो न प्रतस्ते श्रुहित सताम स आदिराजो रचितांजलिर्हरिम स आदिराजो रचितांजलिर्हरिम विलोकितुं न शकनद् अश्रुलोचनः न किंचन वाच स बाष्पो विक्लोभो हृदोपगृह्याम् उपोधादवस्थितः सादिराजो रचितांजलिर्हरिम विलोकितुं नाशकनाद् अश्रुलोचनः न किंचन वाच स बाष्पो विक्लवो हृदोपगुह्याम् उपोधादवस्थितः न किंचित् नो वाचो स बाष्प विक्लवो हृदोपगुह्याम् उपोधादवस्थितः अथावमृज्याश्रुकला विलोकयन् अतृप्तो दृग् गोचरम् आहो पुरुषं पदास्पृशन्तं खितिमंसो उन्नति भिन्नस्तो हस्तो हस्ताग्रो मुरंगो वितिशः अथावमृज्याश्रुकला विलोकयन्नतृप्तदृक् गोचरम् आहुपुरुषं पदास्पृशन्त्यं खितिमंसो उन्नति भिन्नस्तो हस्तावग्रो मुरंगो विद्दिशः श्रीपितुर्वाचो वरान विभो तद्वरोधीश्वराद्बुध श्रीपितुर्वाचो श्रीपितुर्वाचो वरान विभो तद्वरोधीश्वराद्बुध कथं वृणीते गुणो विक्रियात्मनं जे नारकाणम् अपि सन्ति देहिनां तानीशो कैवल्यपते वृणे न च श्रीपितृवाच वरानो विभो तद्वरदेश्वराद्बुधो कथं वृणीते गुणविक्रियात्मनं जे नरकानम् उपि सन्ति देहिनां तान् ईशो कैवल्यपते वृणे न च न कामयेनाथ तदपि अहं क्वचित् न यत्रो युष्मच्चरणाम्बुजासवः न कामयेनाथ तदपि अहं क्वचित् न यत्रो युष्मच्चरणाम्बुजासवः महत्तमान्तहृदयाद्मुखच्युत विधत्सुकरुणायुतमेषमेवरः स उत्तमश्लोको महत्मुखच्युतो भवत्पदाम्बुजसुधाकनानिलः स्मृतिं पुनर्विस्मृतत्तत्त्ववत्मानं कुयोगिनां नो वितरति अलम्बरै यशः शिवं सुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् यशः शिवं सुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् कथं गुणज्ञो विरमेद्विना पशुं श्रीर्यत् प्रवव्रे गुणसङ्ग्रहेच्छया अथा भजे त्वाखिलो पुरुषोत्तमम् अथा भजे त्वाखिलपुरुषोत्तमं गुणालयं पद्मो करेवलालसः अप्याप्ययोरेकपति स्पृधो कलिर्न स्वात्
कृतो तच्चरणैको तानयो जगत जनन्याम जगत जनन्याम जगदीश वैशसम जगत जनन्याम जगदीश वैशसम साद एव साद्देव यत्कर्मणि न समीहितम् करोषि फल्गुरोऽपि उरुदीन वत्सल करोषि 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 फल्गुरोऽपि उरुदीन वत्सल स एव धिष्णे अभिरतस्य किंतया जगज्जनन्या जगदीश वैशसम स्वाद एव यत्कर्मणि स समीहितम् करोषि फल्गु ओपि उरु दीन वत्सलः स एव धिष्णे अभिरतस्य किंतया भजन्ति अथो त्वम् अतो भजन्ति अथो त्वम् अतो एव साधु बुदस् बुदस्तमाया गुणो विभ्रमोदयम् भवत्पदानुस्मरणाद्रिते सतां निमित्तं मन्याद भगवान् न विद्महे भजन्ति अथो भजन्ति अथो त्वम् अतो भजन् भजन्ति अथो त्वम् अतो एव साधवो बुधस्तमाया गुणो विभ्रमोदयं भवत्पदानुस्मरणाद्रिते सतां निमित्तो मन्याद भगवान् न विद्महे मन्ये गिरं ते जगतां विमोहिनी मन्ये गिरं ते जगतां विमोहिनी वरं वृणीष्वे वृणीष्येति वरं वृणीष्येति भजन्तो माथो यत् मन्ये गिरं ते जगतां विमोहिनी मन्ये वरं ते जगतां विमोहिनी वरं वरं वृणीष्वेति भजन्तम् आह भजन्तमाथोयत् भजन्तमाथोयत् मन्ये गिरं ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमाथोयत् वाचानुतन्त्रा यदि ते जनो अशीतः कथं पुनः कर्म करोति मोहितः तन्माययाध्या तन्मायया अध्याजनो ईशो तन्मायया अध्यायनो ईशो खंडितो जदन्यान्द आशास्तो रितात्मनो बुधः तन्मायया अध्याजनो ईशो खंडितो जद अन्यान्द आशास्तो रितात्मनो बुधः जथा चरेद बालो हितं पिता जथा चरेद बाल हितं पिता स्वयं तथा तमेव अर्हसि न समीहितुं तन्मयाया अध्यायनो ईशो खंडितो जद अन्यद आशास्तु रितात्मनो अबुदः अथा चरेद बालो हितं पिता यथा चरेद बाल हितं पिता स्वयं तथा तमेव अर्हसि न समीहितुं श्रीमैत्रुवाच इत्वादिराजेन नूनः नूत नूतः श्रीमत्रुवाच इत्वादिराजेन नूतः स विश्वदृक् श्रीमत्रुवाच इत्वादिराजेन नूतः श्रीमत्रुवाच इत्यादिराजेन नूतः स विश्वदृक् तमाहोराजन् मयि भक्तिरस्तुते दृष्टेदृशि दृष्टेदृशि धीर्मयि ते कृता मया मायां मदीयां तरति स्म दुस्तरां श्रीमैत्रुवाचो इत्वादिराजेन नुतः स विश्वदृक् तमाहो राजन्मयि भक्तिरस्तु ते दृष्टेदृशि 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 धीर्मयि ते कृता यया मायां मदीयां तरति स्म दुस्तरां श्रीमत्रुवाचो इत्वादिराजेन नुतः स विश्वदृक् तमाहो राजन् मयि भक्तिरस्तु ते दृष्टेदृशि धीर्मयि दृष्टेदृशि धीर्मयि ते कृता जया मायां मदीयां तरति स्म दुस्तरां तत्त्वं कुरु मया दिष्टम प्रमत्तो प्रजापते
मदादेश करो लोको सर्वत्राप्नति शोभनम इति वैन्यसो राजर्षेः प्रतिनंद्यार्थो वचः पूजितो अनुगृहीत्वैनम् पूजितो अनुगृहीत्वैनम् गन्तुं चक्रे अच्युतो अच्युतो मतिम् देवर्षि पितृगन्धर्वो देवर्षि पितृगन्धर्वो सिद्धो चरणोपन्नगा किन्नराप्सरसो मत्या खगा भूतानि अनेकशः योग्येश्वरो धिया राज्ञा वाग्वित्वाञ्जलिभक्तितः समा सभाजीता जुजुहु सर्वे वैकुंठानुगतास्ततः योग्येश्वरो धिया राज्ञा वाग् विद्वाञ्जलिभक्तितः सभाजीता जुजुहु सर्वे वैकुंठानुगतास्ततः योग्येश्वरो धिया राज्ञा वाग् विद्वाञ्जलिभक्तितः सभाजीता जुजुहु सर्वे वैकुंठानुगतास्ततः भगवानोऽपि राजर्षेः सोऽपि अध्यायस्योचाच्युतः हरन्निवो मनो अमुष्यो सदामो प्रत्यपद्यतो अदृष्टायो नमस्कृत्य निपुहो संदर्शितात्मनि अव्यक्तायो च देवानां देवायो स्वपुरं जजौ। इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां चतुर्थ स्कन्धे पितृचरिते पितुस्तव नामो विंशोऽध्यायो समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां चतुर्थ स्कन्धे एकोविंशोऽध्यायः श्रीमैत्रुवाच मोक्ति कई श्रीमैत्रुवाच मोक्ति कही कुसुमस्रग्भिर् दुकुलै सर्णतोरणै महासूरभिर् भीर्धूपैर्मण्डितं तत्र तत्र वै श्रीमैत्रुवाच मोक्ति कई कुसुमस्रग्भिर् दुकुलैर् सर्णतोरणै महासूरभिर्धूपैर्मण्डितं तत्र तत्र वै श्रीमैत्रुवाच मौक्तिकै कुसुमस्रग्भिर्दुकुलैः शरणतोरणैः महासूरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनागुरुतोयाद्रो रथ्याच्चत्तरमार्गवत् पुष्पाक्षतो फलैस्त्वल्वै काल्लाजै अर्चिभिरर्चितं चन्दनागुरुतयाद्रो रथ्याच्चरो मार्गवत् पुष्पाक्षतो फलैस्त्वक्वैर्लाजैरभि राजैरर्चिभिरर्चितं श्रीमत्वाच मोक्तिकोई कुसुमस्रग्भिर्दुकुलोई शरणतोरणै महासूरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनागुरुतो याद्रो रथ्याच्चत्तरमार्गवत् पुष्पाक्षतो फलैस्तोक्वै लाजैरर्चिभिरर्चितं सवृन्त्वै कदलीस्तम्बै पूगपोतैः परिष्कृतं तरुपल्लवमालाभिः सर्वतो समलङ्कृतं प्रजास्त्वं दीपबलिभिः संभृता शेषमङ्गलैः
अभियोरमस्तु कन्याश्च अभियोरमस्तु कन्यांश्च मृष्टकुंडलो मंडिता शंखो दुंदुभी घोषेण ब्रह्म घोषेण चारित्यम विवेशो भवनं वीरास्तु यमानो गतस्मयः पूजितो पूजयामासु तत्र तत्र महायशः पौराणो जनो पदांस्तांस्तान् प्रीतः प्रियवरप्रदः पूजितः पूजयामासु यत्र यत्र महायशः पौराणो जानो पदांस्तांस्तान् प्रीतः प्रियवरप्रदः स एवम् आदिन्यावनवद्धच स्थितः स एवम् आदिन्यावनवद्धच स्थितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् ससासो अवनिमण्डलं कुर्वन् ससासौ अवनिमण्डलं यशः स्फीतं निधायारुरुहे परमपदं स एवम् आदिन्यावनवद्धच स्थितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् ससासौ अवनिमण्डलं यशः स्फीतं निधायारुरुहे परमपदं श्रीसुत उवाच तदादिरायुस्व यशो विज्यम्बितं गुणैरशेषैर्गुणोवात् सभाजितं खत्या महाभागवतो संपद्यते कौशारविबं कौशारवौ इवं प्राहो गृणन्तमर्चन श्रीसुतवाचो तदादिराजस्व जसो वृज्यमृतं गुणैरशेषैर्गुणवत्सभाजितं खत्या महाभागवतो संपद्यते कौशारवौ इवं प्राहो गृह्णन्तमर्चयन् श्रीविदुर्वाचो सो अभिषिक्तः पृथुर्विप्रो लब्धाशेषसुरारहणः श्रीविदुर्वाचो सो अभिषिक्तः पृथुर्विप्रैर्लब्धाशेषसुरारहण बिभ्रत्स वैष्णवं तेयो बार्होर्याभ्यां दुदोहुगां को नु अश्वकीर्तिं न शृण्वन्ति अभिज्ञो यद् विक्रमोच्छिष्टो मशेषभूपः लोकाः सपाला उपजीवन्ति कामम् अद्वापि तन्मे वधु कर्मशुद्ध्यं श्रीमत्रुवाचो गंगा जमुनयोर्नद्योरन्तराक्षेत्रो मा वसन् आरभ्यानेव भुवजे भोगानो पुन्नो जिहासया सर्वत्रास्खलिता देशो सप्तो दीपैको दण्डधिक् अन्नत्रो ब्राह्मणो कुलाद् अन्नत्राच्युतो गोत्रतः एकोदाशीद् महाशत्रो दीक्षा एकोदाशीद् महाशत्रो दीक्षा तत्रो दिवौकशां समाजो ब्रह्मर्षिणाञ्च राजर्षिणाञ्च सत्तमो तस्मिन् अर्हत्सु सर्वेषु सर्चितेषु यथार्हतः तस्मिन् अर्हत्सु सर्वेषु सर्चितेषु सर्चितेषु यथार्हत तस्मिन् अर्हत्सु सर्वेषु सर्चितेषु यथार्हतः उत्थितः सदसो मध्ये तारानाम् उडोराडिव प्रांशु पीनायतु भुजो गौरः कञ्जारुणीक्षणः सुनासः सुमुखः सम्मोह पीनासः सुदीय सुदीयस्मितः बुडो भक्षा बृहत्श्रोणीर् बुडो भक्षा बृहत्श्रोणीर् बलिबलगुदरः बुडो भक्षा बृहत्श्रोणीर् बलिबलगुदरो दलुदरः आवर्तनाभिरोजस्वी काञ्चनो उरुरुदोग्रपात् बुडो भक्षा बृहत्श्रोणीर्बलिबलगुदलोदरः आवर्तनाभिरजस्वी
कांचनो उरु रुदोग्रपात सूक्ष्म वक्रासीत स्निग्धो सूक्ष्म वक्रासीत स्निग्धो मूर्धजो कंदुक कंबुकंदर महाधने दुकुलाग्रे परिधायोपवीतम च परिधायोपवीतम च व्यंजिताशेषगात्रो व्यंजिताशेषगात्रो श्रीर्नियमेनस्तभूषण कृष्णाजीनधरो श्रीमान् कुशोपानिः कृतोचितः शिशिरो स्निग्धोताराक्ष शिशिरो स्निग्धोताराक्ष समक्षतो समन्ततः उचीबानिदं उर्वेशः सदहो संहर्षयन् इव चारुचित्रपदं स्नक्ष्णं मृष्टं गुरं अभिक्लवं सर्वेषाम् उपकरणार्थं तदा अनुबदन्नीव श्रीराजोवाच सभ्यः शृणुतो श्रीराजोवाचो सभ्यः शृणुतो भद्रं वो साधवोज इहागतः सत्सु जिज्ञासुभिर्धर्म आवेद्यं समनीषितम् अहम् दंडधरो राजा प्रजानमिहो योषितः रक्षिता वृत्तिदः सेषु सेतुषु स्थापिता पृथक् तस्मे तद् अनुष्ठानात् जन्नाहुर्ब्रह्मवादिनः लोकाशु काम काम संदोहा यस्सो तुष्यति दिष्ट दिक् स उद्धरेत् करम राजा प्रजा धर्मेषु अशिक्षयन् प्रजानं समलं भुङ्क्ति भगञ्च स्वं जहाति स तत्प्रजाभर्तिर्पिन्द्वार्थं सार्थो मेवानुसृयतो कुरुताधक्षजो धीर स्तर्हि मे अनुग्रहो कृतः तत्प्रजाभर्ति पिण्ड्वार्थं स्वार्थो मेवा न सूयतः कुरुताधक्षजो धीयः स्तर्हि मे अनुग्रहो कृतः तत्प्रजाभर्ति पिण्ड्वार्थं तत्प्रजाभर्तिर्पिण्ड्यार्थं सार्थो मेवानुसूयतः कुरुताधक्षजो धियः स्तर्हि मे अनुग्रहो कृतः जूयं तदनुमोदध्यं पितृदेवर्षयामलः कर्तुः स्वास्तुरनु ज्ञातुस्तुल्यो तत्प्रत्यो तत्फलं जूयं तदनुमोदध्यं पितृदेव ऋषय अमला जूयं तदनुमोदध्यं पितृदेवर्षयो देवर्षयामलः जूयं तदनुमोदध्यं पितृदेवर्षयो यामलः अमलः जूयं तदनुमोदध्यं पितृदेवर्षयो यामलः जूयं तदनुमोदध्यं पितृदेवर्षयो सयोयाम आमोलः कर्तुशास् स्तुरनु ज्ञातुस्तुल्यो कर्तुः स्वा स्तुरनु ज्ञास्तुल्यो तत्प्रत्यो तत्फलं जूयं तदनुमोदध्यं पितृदेवर्षयामल आमलः कर्तुः शास्तुरानुज्ञातुस्तुल्यं तत्प्रत्यो तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिद्दर्होसत्तमा इहामुत्रो च लक्षन्ते ज्योत्स्नाभत्तो कचिद्भुवः मनोरुत्तानपादस्य ध्रुवस्वापि महीपतिः
प्रियव्रतस्व राजसेर अंगश्वासमत पितुः पितुः ईदृशानाम ईदृशानाम अथान्येषाम अंगस्य ईदृशानाम अथान्येषाम अंगस्य च भवस्य च प्रह्लादस्य वरिश्चापि कृत्योमस्ति गदाभृता दौहित्वादिर्निते मृत्यो दौहित्रादिन्निते मृत्योः शोचानो धर्मो विमोहितानो वर्गो सर्गापवर्गाणां प्राहिणैकात्मो हेतुना तत्पादसेवाभिरुचिस्तपस्वीनाम् अशेषजन्मोपोचितं बलं धियः यत्पादसेवाभिरुचिस्तपस्वीनाम् अशेषजन्मोपोचितं बलं धियः सद्योः खिनोति अन्यमेधति सति यथा पदाङ्गुष्ठविनिसृता सरित् विनिर्धित्वा शेषो मनोमलः विनिर्धिता शेषो मनोमलः अपमानसंज्ञविज्ञानविशेषविरजवान् यदङ्घ्रिमूले कृतकेतनो पुनर्न संसृतिं क्लेशो वहां प्रपद्ये तमेव जूयं भजतात्मवृत्तिभिर्मनोवचः कायो गुणैस्वकर्मभिः अमायिनः कामो धुगाङ्घ्रिपङ्कजं यथाधिकारावोषितार्थसिद्धयोः अशाविहानेकगुणो अगुणोदरः असाविहानेको गुणो अगुणो अधरः पृथग्विदो द्रव्यगुणो क्रियोक्तिभिः सम्पद्यते अर्थाशयोलिङ्गमात्मभिर्विशोध्यविज्ञानघनः स्वरूपतः प्रधानकालाशयो धर्मसङ्ग्रहे शरीर एष प्रतिपद्यो चेतनम् क्रियाफलत्वेन विभूतिर्विभावते यथा नोलदारसु तद्गुणात्मकः अहो ममामि वितरन्ति अनुग्रहं हरिं गुरुं जग्गोभुजाम् अधीश्वरं सधर्मयोगेन यजन्ति मामका निरन्तरं खौनितले धीरव्रतः मा यातु ते यः प्रभवेद् महद्भिस्थितिक्षया तपसा विद्यया च दिदीप्यमानो अजितो देवतानां कुले स्वयं राजो कुलाद् दियानां ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरिर्यच्चरणाभिवन्दनात् अबापो लक्ष्मी मनोपायिनीं यशो यगत्प्रवित्रञ्च महत्तमाग्रणी यत्सेवया शेषो गुहाशयोः षडाळो विप्रो प्रियो स्तुष्यति काममीश्वरः तदेवो त्वद्धर्मो परैर् विनीतये सर्वात्मना ब्रह्मकुलं निषेवतां पुमान् लभेतानुति बेलमात्मनः पुमान् लभेतान् अतिबेल आत्मनः प्रसीदतो अन्ति अन्तसं स्वस्वयं पुमान् लभेतान् अतिबेलमात्मनः प्रसीदतो अत्यंत समं शतो स्वयं तन्नित्तो संबंध निषेवया ततो परं किम् अत्रास्ति शुकं हविर्भुजाम् अस्नात्यनन्तखलु तत्तको विदोई श्रद्धाहुतं जन्मुखो इज्जमानोभि न वै तथा चेतनया बहिष्कृते हुतासने परमहंसो पर्जगु यद्ब्रह्म नित्यं विरोजं सनातनं
श्रद्धा तपमंगम तपमंगलम मौनो संयमय यद ब्रह्म नित्यं विरजन सनातनं श्रद्धा तपो मंगलो मौनो संयमय समाधि विभ्रति हार हार्थो दृष्ट्वै यत्रेदं आदर्शो इवाभवासि तेषामहं पाद सरोजरेणु मैया वहि आधि किरीटो मायु किरीटमाय तेषां पाद सरोजरेणुर्मय्या बहिहाधिकीरीटमायुः येषामहं पाद सरोजरेणुर्मय्या बहिहाधि किरीटमायुः यं नित्यदा बिभ्रतो आसु पापं नश्यति अमं नश्यति अमं सर्वगुणा भजन्ति गुणायनं गुणायनं शीलधनं गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणते ओनु संपदः गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणते अनु संपदः प्रसीदतां ब्रह्मकुलं गवाञ्च जनार्दनः सानुचरस्समह्यं श्रीमत्रवाचो इति ब्रुवाणं निपतिं पितृदेवो दियातयो तुष्टुभूर्हिष्टमनसः साधुवादेन साधव पुत्रेण जयति लोकानिति सत्यवती श्रुतिः ब्रह्मदण्डहतो पापो यद्वेनो अत्तरत् अत्तरत्तमः हिरण्यकशिपुश्चापि हिरण्यकशिपुश्चापि भगवद्निन्दया तमः बिभिक्षुरत्तगात् सूनः प्रह्लादस्यानुभावतः वीरोवर्यो पितः कृत्वा वीरवर्यो पितः पृथा समः सञ्जीव शाश्वति जस्येदस्वच्युते जस्येदस्वच्युते भक्तिः सर्वलोकैको भर्तरि वीरवर्यो पितः पृथ्वा समः सञ्जीवो शाश्वति जस्येद अस्वच्युते भक्तिः सर्वलोकैको भर्तरि अहो वयम् हि अद्दो अहो वयम् हि अद्दो प्रवित्तकीर्ति तयैव नाथेन मुकुन्दनाथ या उत्तमश्लोको तमस्यो विष्णोर्ब्रह्मण्यो देवस्यो कथां विनक्ति नात्याद्भूतमिदं नाथो नात्याद्भूतमिदं नाथो तवाजिव्यानुशासनं तवाजिव्यानुशासनं प्रजानुरागो महतां प्रकृतिः करुणात्मनम् अद्दो नस्तमसः पारस्तयो अद्दो नस्तमसः पारस्तयो उपसादितः प्रभु अद्दो नस्तमसः पारस्तयोपास उपसादितो प्रभु अद्दो नस्तमसः पारस्तयो उपसादित प्रभु ब्रह्मतां नष्टदृष्टीणां कर्मभिर्दैव संगीतै नमो विशुद्धसत्ताय पुरुषाय महीयसे जो ब्रह्म खत्रम् आविश्वो विभक्तिदं सतेयसा विभक्तिरिदं सतेयसा इति श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिकां चतुर्थस्कन्धे पृथुचरिते एकोनविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंसं संहितायां वैयासिकां चतुर्थस्कन्धे द्वादशोऽध्यायः प्रारम्भः श्रीमैत्र उवाच ध्रुवं
ध्रुवं निवृत्तं प्रतिबुद्धो।